पादम् सामूढावसियात्वाग्निसूरे स्वाहा त्रीपादाब्धिचक्रामे विष्णुर्गोपादाभ्याः आतो धर्माणि धारयन्ना। परमात्म भक्तिं ज्ञानं च वैराग्ययुक्तम्। वागर्थाव्य संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र सभायां समुपस्थिताः अस्माकं गुरुचरणाः तत्र नति प्रणम निवेद्य एवं च सर्वानपि उपस्थितान् विद्यार्थिनः एवं च सन्त महाभागान् प्रणम्य अद्य वयं हलन्त्यम् इति तत्र श्रीमता भट्टोजीलिखितेन तत्र कौमुद्यां हलन्त्यम् इत्यस्य द्विवारं पाठः कृतः। तर्हि यत् प्रथमोपात्तं हलन्त्यम् इति आवृत्तभूतं यत् हलन्त्यं सूत्रं वर्तते तस्य उपरि इदानीं प्रौढमनोरमादिशायां तत्र अस्माभिः विचारः क्रियते। सर्वादौ प्रश्नः भवति यत् आवृत्तिभूतं हलन्त्यम् इत्यत्र इति समस्तम् अस्ति उत असमस्तं वर्तते। यदा समस्तम् अस्ति तर्हि कः समासः वर्तते एवं च केन सूत्रेण अत्र समासः वर्तते एवं च तस्य सूत्रस्य अर्थः कः वर्तते एवं च तस्य सूत्रार्थस्य समन्वयः कथं भवति इति अस्माकं प्रश्नः वर्तते। इसको निकाल लेते हैं। श्रीमद्भिः प्रतिपादितं यत् श्रीमता भट्टोजीदीक्षितेन स्वकीये ग्रन्थे वैयाकरण सिद्धान्त ग्रन्थे हलन्त्यम् इति द्विवारं पठितं। तत्र अन्य हलन्त्यम् आदिरन्त्येन सहिता इत्यनयोः सूत्रयोः मध्ये अन्योन्याश्रयदोषः वर्तते। तद्दोषवारणायैव श्रीमता भट्टोजीदीक्षितेन द्विवारम् आवृत्तिः कृता। परन्तु अत्र आवृत्तिभूत हलन्त्यमिति सूत्रे कः समस्तं पदम् उत वा असमस्तं पदं, समस्तं चेत् कः समासः एवं च केन सूत्रेण समासः, अथ च सूत्रस्य अर्थः कः, सूत्रस्य समन्वयप्रकारस्य कः इति श्रीमद्भिः जिज्ञासितं। तत्र उच्यते मया हलन्त्यम् इति समस्तं पदं वर्तते। तर्हि अत्र हलि अन्त्यम् इति विग्रहे सप्तमी सौण्डैः इत्यनेन सूत्रेण अत्र सप्तमी समासः भवति। यतोहि सप्तमी सौण्डैः इति सूत्रस्य अर्थो वर्तते यत् सप्तम्यन्ता भिन्नं सुबन्तं समर्थेन सौण्डादि गणपठित प्रातिपदिक प्राकृतिक समर्थैः सुबन्तैः सह वासमसते तदा तत्पुरुषः। अत्र सप्तम्यन्ता भिन्नं पदं वर्तते हलिङि इति एवं च सौण्डादि गणपठित प्रातिपदिक प्राकृतिक समर्थ सुबन्तं वर्तते अन्त्यसु। तस्य हलिङि इत्यस्य अन्त्यसु इत्यनेन साकम् अनेन सूत्रेण समासः भवति। अतः हलन्त्यम् इति रूपस्य सिद्धिर्भवति। अतः हलन्त्यम् इति समस्तं पदं वर्तते। एवं च हलन्त्यम् इति सूत्रस्य अर्थः भवति यत् हल् सूत्रे अन्त्यम् इति संज्ञा भवतु, अर्थात् हल् घटकी भूतः या अन्त्यः तस्य इति संज्ञा भवतु। एवं रीत्या इत्पदार्थस्य ज्ञानं भवति। तदनन्तरम् आदिरन्त्येन सहिता इति सूत्रस्य वाक्यार्थज्ञानं भवति। अतः आक् आच् इत्यादि हल् इत्यादि प्रत्याहाराणां सिद्धिर्भवति। अतः हल् पदार्थस्य ज्ञानं भवति। अतः अन्योन्याश्रयदोषः वार्यते। श्रीगुरुभ्यो नमः। अत्र महोदयैः प्रतिपादितं यत् आवृत्तहलन्त्यं सूत्रे सप्तमी सौण्डैः अनेन शास्त्रेण अत्र सप्तमी तत्पुरुषसमासः विद्यते। यतोहि सप्तमी सौण्डैः यस्य सूत्रस्य अर्थः वर्तते सप्तम्यन्ता भिन्नं सुबन्तं
सौंडादिगण पठित प्रातिपदिक प्रकृतिक समर्थै सुबन्तै सावासनस्य तेथ च तत्पुरुषः त्रय्यत्र हलियन्त्यं हलन्त्यम् इति लौकिक विग्रहं वर्तते एवञ्च हलगीयन्तसु इत्यलौकिक विग्रहे सप्तम्यन्ता भिन्नं सुबन्तं हलगीति तस्य सौंडादिगण पठित प्रातिपदिक प्रकृतिक समर्थेन सुबन्तेन अन्त्यसु इत्यनेन शाकं समासः भवति तदनन्तरं प्रातिपदिक संज्ञा तदनन्तरं सुबोधातु प्रातिपदिकयो अनेन सूत्रेण सुब्लुक् भवति एवञ्च तदनन्तरं कृतज्ञ समासः अनेन सूत्रेण समासस्य प्रातिपदिक संज्ञा भवति एवञ्च हल हलन्त्यम् इति सिद्ध्यति एवं रीत्या अत्र अन्योन्याश्रय दोषस्य वारणं कृतः भवद्भिः तर्हि उच्यते मया अत्र आवृत्त हलन्त्यं सूत्रे सप्तमे तत्पुरुष समासः नैव कर्तुं शक्यते यतोहि अत्र सप्तमी सौण्डैः अस्य अर्थः वर्तते सप्तम्यन्ताभिन्नं सुबन्तं सौण्डादिगण पठित प्रातिपदिक प्रकृतिक समर्थैः सुबन्तैः सावासमस्यते स तत्पुरुषः तर्हि अत्र अन्ते इत्यस्य सौण्डादिगण पठिते सौण्डादिगणे पाठः नास्ति अतः सौण्डादिगणे पाठाभावात् अत्र हलगीति सप्तम्यन्ताभिन्नं सुबन्तम् इत्यस्य अत्र अन्त्यसु इत्यनेन साकं समासः कर्तुं नैव शक्यते तर्हि अत्र कथं श्रीमद्भिः उक्तं यत् आवृत्त हलन्त्यं सूत्रे सप्तमे तत्पुरुष समासः तर्हि अत्र आवृत्त हलन्त्यं सूत्रे सप्तमे तत्पुरुष समासः नास्ति तर्हि अत्र कः समासः वर्तते इति मया जिज्ञासा श्रीमद्भिः उक्तं पृष्टं वा यत्र सप्तमी सौण्डैः इत्यनेन सूत्रेण अत्र समासः भवितुं नार्हति यतोहि सौण्डादिगणे अन्त्यशब्दस्य पाठः नास्ति अतः सप्तम्यन्ताभिन्नं सुबन्तं तु हल्गी इति वर्तते परन्तु अन्त्यस्यो इति सौण्डादिगणे पठित प्रातिपदिक प्रकृतिक समर्थ सुबन्तं नास्ति अतः न भविष्यति तेन सूत्रेण समासः तर्हि कथम् अत्र सप्तमी तत्पुरुष समासः वर्तते इति श्रीमद्भिः कथं प्रतिपादितम् इति श्रीमतां प्रश्नः वर्तते अत्र उच्यते मया यत् सप्तमी सौण्डैः इत्यस्य योग विभागः क्रियते तर्हि सप्तमी इति एको योगः भविष्यति सौण्डैः इति द्वयो योगः भविष्यति प्रथमयोगे सप्तमी इत्यत्र शुभामन्त्रे पराङ्गच्छति इत्यनेन सूत्रेण सुपिति आगच्छति एवञ्च ससुपा इत्यनेन सुपा आगच्छति तर्हि प्रथमस्य योगस्य अर्थः भविष्यति सप्तम्यन्ताभिन्नं सुबन्तं समर्थेन सुबन्तेन साकं समस्यते एवञ्च सौण्डैः इत्यत्र सप्तमी गच्छति पुनश्च तस्य अर्थः भविष्यति सप्तम्यन्ताभिन्नं सुबन्तं सौण्डादिगण पठित प्रातिपदिक प्रकृतिक समर्थैः सुबन्तैः सह समस्यते तर्हि अस्माभिः अत्र हलगी अन्त्यसु इत्यत्र प्रथमयोगेन नाम सप्तमी इति योगेन अत्र समासः क्रियते कथम् इति चेत् तर्हि सप्तम्यन्ताभिन्नं सुबन्तं वर्तते हलगी इति सुबन्तम् एवञ्च अस्य समर्थेन सुबन्तेन साकं नाम अन्त्यस्य इत्यनेन साकं भविष्यति समासः तर्हि अत्र सप्तमी इति योगविभागादेव अत्र सप्तमी तत्पुरुष समासः वर्तते तर्हि नास्ति काचन शङ्का इत्यत्र हलन्त्यम् इत्यस्य अर्थश्च भवति हल् सूत्रे अंशः भवद्भिः प्रतिपादितं यत् हल्ये अन्त्यसु इति अलौकिक विग्रहे सप्तमी इति योगेन अत्र समासः भवति अर्थात् सप्तमी इत्यस्य अर्थः भवति सप्तम्यन्तं सुबन्तं समर्थेन सुबन्तेन साकं समस्यते इति अत्र सप्तम्यन्तं सुबन्तं वर्तते हल्ये तस्य अन्त्यसु इत्यनेन समर्थेन सुबन्तेन सह समासः भविष्यति ततः हलन्त्यमिति रूपस्य सिद्धे भविष्यत्येव अतः हल् सूत्रे अन्त्यम् इति संज्ञा भवतु इति अर्थो भविष्यति इति श्रीमद्भिः प्रतिपादितं परन्तु तन्न समीचीनं यतोहि एकः नियमः वर्तते कारकाणां क्रियायाम् एव अन्वयः अर्थात् अत्र नियमस्य का अत्र एतस्य नियमस्य का उपयोगः स्वभावः एव वर्तते कारकाणां समासः करणीयः वर्तते कारकत्वं किमर्थं प्रतिपादयति हल्येति कारकं वर्तते तस्य अस्ति अत्र अस्ति क्रियायाः अत्यहारः क्रियते तर्हि हल्येति कारकस्य अस्ति क्रियायाम् अन्वयः भविष्यति तर्हि सापेक्षम् असमर्थः अतः अत्र हल् यः अधिकरणकारकः वर्तते सः सापेक्षं वर्तते कथं सापेक्षं केन सापेक्षं हल् इत्यस्य क्रियायाम् अन्वयः भविष्यति अतः क्रिया तर्हि क्रिया सापेक्षा भविष्यति क्रिया सापेक्षा हल् इति अधिकरणं भविष्यति अतः अन्त्यसु इत्यनेन साकं तस्य अन्वयः भवितुं न शक्यते अतः वर्तते सामर्थ्यं नास्ति सामर्थ्यम् अर्थात् ययोः पदयोः समासः चिकित्सितः तयोः पदार्थयोः परस्परं सम्बन्धत्वं सामर्थ्यम् अर्थात् तु सामर्थ्यमेव नास्ति सामर्थ्याभावात् समासोऽपि नैव भविष्यति अतः अत्र हल् इति अधिकरणकारकस्य क्रियायाम् अन्वयः भविष्यति अतः भविष्यति तत्र समासः करणीयः समासः कुत्र भवति यत्र
सामर्थ्यं भवति यतोहि समर्थापदविधि सूत्रात् किम् आगच्छति समर्था इति पदम् आगच्छति तर्हि यत्र सामर्थ्यं भवति तत्रैव समासः भवति अत्र सामर्थ्यं सामर्थ्यं नास्ति सामर्थ्याभावात् सप्तमी इति योगेन अत्र समासः कर्तुं नैव शक्यते कथं भवद्भिः अत्र सप्तमी इति योगेन समासः कृतः इति मदीयः प्रश्नः कीदृशा सामर्थ्यम् एकाकिभावरूपं सामर्थ्यम् अत्र आवश्यकं परन्तु एकाकिभावस्तु समासे एव अयं समास अत्र कथम् एकाकिभावः सामर्थ्यं वर्तते सामर्थ्यमस्ति अथवा अतः कथम् अत्र समासः राजपुरुषः इत्यत्र सामर्थ्यम् एकाकिभावरूपं सामर्थ्यं समासे राजन्दासपुरुषेषु इत्यत्र एकाकिभावरूपं सामर्थ्यं नास्ति समासे एव न उच्यते आक्षेपत्रे वृत्तिविग्रहः समानार्थकत्वमेव इति धिया अत्र वृत्तमपि आक्षेपः क्रियते विग्रहे एकार्थभावस्य आक्षेपः क्रियते आक्षेप इत्युक्ते आरोपः क्रियते इति रीत्या तत्र सामर्थ्यं वर्तते वृत्तिविग्रहः समानार्थकत्वं सम्पादनाय किं क्रियते एकाकी अलौकिकविग्रहे नास्ति अलौकिकविग्रहवाक्ये किं क्रियते एकाकीभावस्य वृत्तित्वस्य आरोपः क्रियते तेन समानार्थकत्वं भवति समानार्थकं भवति अत्र सामर्थ्यं नास्ति सामर्थ्यावत् कथम् अत्र सप्तमी इति योगेन समासः भवति इति मदीयः प्रश्नः अत्र श्रीमद्भिः उक्तं यत् अत्र हलन्त्यम् इत्यत्र सप्तमी योग विभागेन अत्र समासः नैव नहीं है दबा दिए कुछ इधर उधर कर दिया सप्तमी योग विभागेन अत्र समासः नैव कर्तुं शक्यते यतोहि समासः तत्रैव भवति यत्र सामर्थ्यं भवति तर्हि सामर्थ्यं नाम ययोः पदयोः समासः चिकीर्षितः तयोः पदयोः परस्परान्वयित्वं सामर्थ्यं तर्हि यत्र हल्गी इत्यस्य अन्त्यसु इत्यनेन साकं समासः चिकीर्षितः तर्हि यत्र हल्गी इत्यस्य अन्त्यसु इत्यनेन साकं यदा परस्परम् अन्वयः भवति तदैव सामर्थ्यं भवति किन्तु अत्र हल्गी हल् इति अधिकरणं वर्तते अतः तत्र अधिकरणकारकस्य क्रियायाम् एव अन्वयः इति धिया अत्र अधिकरणकारकस्य विद्यमानक्रियायाम् अन्वयः वर्तते न तु अन्त्यसु इत्यनेन साकं तर्हि यत्र अन्वयाभावात् अत्र सामर्थ्यं नास्ति तर्हि यत्र सामर्थ्याभावात् सप्तमी योग विभागेन अत्र समासः नैव भवति इति श्रीमद्भिः प्रतिपादितं तत्र उच्यते मया अत्र अधिकरणकारकस्य कर्तृकर्मद्वारा क्रियायाम् अन्वयः भवति एवञ्च नियमः वर्तते यत् यद्द्वारा यस्य क्रियायाम् अन्वयः तद्द्वारे तस्य सामर्थ्यं यथा देवदत्तः कटे आस्ते इत्यत्र कट इत्यस्य देवदत्त इत्यत्र आस्ते अत्र आसनक्रियायां स्वावृत्तिवृत्तित्व सम्बन्धेन अन्वयः भवति तर्हि स्वा इति कटमिति स्वावृत्ति देवदत्तस्य तद्वृत्तित्व आसनक्रियायां वर्तते तद्वदेव अत्रापि अत्र स्वा हल् इति अधिकरणकारकं स्वावृत्ति अन्ते इत्यत्र एवञ्च तद्वृत्तित्व विद्यमानक्रियायां वर्तते अतः अत्र हल् इति अधिकरणकारकस्य स्वावृत्तिवृत्तित्व सम्बन्धेन अत्र विद्यमानक्रियायाम् अन्वयः वर्तते एवञ्च अत्र हल् इत्यस्य अन्ते इत्यनेन द्वारा अत्र विद्यमानक्रियायाम् अन्वयः वर्तते अतः यद्द्वारा यस्य क्रियायाम् अन्वयः तद्द्वारैव तस्य सामर्थ्यम् इति धिया अत्र सामर्थ्यं वर्तते अतः अत्र सप्तमी योग विभागात् अत्र समासः भवति तर्हि कृते च समासे अर्थः भवति हल् सूत्रे अन्त्यं स्यात् श्रीमद्युक्तं यदत्र हल्गी अन्तिषु इत्यत्र परस्परं सामर्थ्यं वर्तते परस्पर अन्वयः वर्तते अतः सामर्थ्यं वर्तते कथमिति चेत् यतोहि अधिकरणकारकस्य भौतिक्रियायाम् अन्वयः इति तु सिद्धं वर्तते परन्तु साक्षात् क्रियायाम् अन्वयः न भवति यत्तु कर्तृकर्मद्वारैव तत्र क्रियायाम् अन्वयः भवति तर्हि यदा अधिकरणकारकस्य क्रियायाम् अन्वयः भवति तर्हि स्ववृत्तिवृत्तित्वसम्बन्धेन भवति एवञ्च क्रियायाः तत्र स्वाश्रयाश्रयत्वसम्बन्धेन भवति यथा श्रीमद्भिः उक्तं यत् देवदत्तः कटे आस्ति इत्यत्र कट अधिकरणस्य कटाधिकरणस्य तत्र देवदत्तवृत्ति आत्मक्रियायां स्ववृत्तिवृत्तित्वसम्बन्धेन अन्वयः भवति नाम देवदत्तद्वारा तत्र अन्वयः भवति क्रियायाम् एवञ्च क्रियायाः स्वाश्रयाश्रयत्वसम्बन्धे तत्र भवति एव अतः नियमोऽपि वर्तते यत् यद्द्वारा यस्य क्रियाजनकत्वं क्रियान्वयित्वं वा तद्द्वारे तस्य सामर्थ्यं तर्हि अधिकरणकारकस्य देवदत्तद्वारैव तत्र आसनक्रियायाम् अन्वयः वर्तते आसनक्रियाजनकत्वं वर्तते अतः तेनैव तद्द्वारे तस्य सामर्थ्यम् अस्माभिः स्वीक्रियते इति रीत्या अत्रापि हल् अधिकरणस्य अन्त्यपदार्थेन एव तत्र क्रियायाम् अन्वयः वर्तते अतः अन्त्यपदार्थेन साकम् अस्ति सम्बन्धः अन्वयः वर्तते सामर्थ्यं वर्तते अतः
हलगी अंत्यस्व इत्यत्र सप्तमीति योग विभागेन समास करणे नास्ति अस्ति सामर्थ्यं नास्तिकाचन हानि इति श्रीमद्भिः उक्तम्। अत्र उच्यते मया यत् श्रीमद्भिः उक्तं यत् सप्तमीति योग विभागेन समासः भवति तर्हि उच्यते यथा द्वितीयासिताति गतितत्ताश्च द्वितीयासिताति पतितगताद्यश्च प्राप्ता बन्धैः इत्यादि द्वितीयादि तत्पुरुष संज्ञा द्वितीयादि समास विधायकानां सूत्राणि यथा भाष्ये योग विभागः दृश्यते तद्वदेव सप्तमी सौंदर्य इत्यस्य योग विभागः भाष्ये न दृश्यते नाम भाष्ये सप्तमी सौंदर्य इत्यस्य योग विभागः नास्ति अतः सप्तमीति योग विभागेन अत्र समासः कर्तुं न शक्यते तर्हि कथं श्रीमद्भिः अत्र सप्तमीति योग विभागेन समासः स्वीक्रियते यदि स्वीक्रियते चेत् तदा भाष्येन साकं तस्य विरोधः भविष्यति तर्हि कथम् अत्र श्रीमद्भिः सप्तमी तत्पुरुष समासः इति प्रतिपादितः। श्रीमद्भिः प्रतिपादितं यत् अत्र सप्तमीति योगेन समासः कर्तुमेव शक्यते यतोहि द्वितीयासिताति तत्पतितगतावस्था प्राप्ता बन्धैः इत्यादि समासविधायकानां शास्त्राणां तथा भाष्ये योगविभागः दृश्यते तथैव सप्तमी सौंदर्य सूत्रस्य भाष्ये योगविभागः न दृश्यते अतः ज्ञायते यत् सप्तमीति योगः नास्ति अतः अत्रापि सप्तमीति योगेन समासः कर्तुं नैव शक्यते। कथम् अत्र सप्तमी समासः भवति इति श्रीमद्भिः जिज्ञासितं परन्तु तत्र सप्तमी समासः कर्तुं नैव शक्यते अतः सुप्सुप इति सूत्रानन्तरं धावनं करिष्यते। सुप्सुप इति सूत्रस्य अर्थः भविष्यति यत् सुप्सुप इति सूत्रस्य अर्थो वर्तते यत् सुपा इति सूत्रमस्ति कुत्र सुप इति सूत्रं वर्तते सुपा इति सूत्रमपि नास्ति योगः सः सुप इत्यस्य योगः वर्तते तस्य किं तात्पर्यं सुपा इति सूत्रस्य तात्पर्यं सुप्सुप इति सूत्रस्य तात्पर्यं वर्तते सुपा इति सूत्रं वर्तते अरे सुपा इति सूत्रमस्ति सः सुप इति सूत्रं वर्तते तयोः सूत्रयोः तस्य सूत्रस्य योगः क्रियते तर्हि सः इति योग एकः योगः सुप इति द्वितीयो योगः तर्हि सुप इत्यस्य सूत्रे सुप इत्यस्य अनुवृत्तिः भवति तर्हि सूत्रस्य अर्थः भवति यत् सुबन्तं समर्थेन सुपा समर्थेन सा समस्यते सुपा इत्युक्ते सुबन्तं समर्थेन सबन्धेन समस्यते तर्हि हाल् इति सुबन्तं वर्तते तस्य अन्त्यसु इति समर्थेन सबन्धेन सह समासः भविष्यति तर्हि हलन्तम् इति सूत्रस्य सिद्धिर्भविष्यति तर्हि हाल् सूत्रे अन्त्य संज्ञा भवति इति सूत्रस्य अर्थः भवति अत्र सप्तमी समासेन कापि क्षतिः। अत्र श्रीमद्भिः उक्तं यत् अत्र आवृत्त हलन्त्यं सूत्रे सुप्सुपानेन अत्र योग विभागेन अत्र सुप्सुपा समासः वर्तते तस्य अर्थः वर्तते सुबन्तं समर्थेन सुबन्तेन सह वा समस्यते तर्हि यत्र सुबन्तं हलगीति सुबन्तं तस्य समर्थेन सुबन्तेन अन्त्यसु इत्यनेन सह समस्यते तर्हि यत्र समासः भवति तर्हि उच्यते अत्र सुप्सुपा समासः अगतिगतिकः वर्तते यतोहि तर्हि अगतिगतिको नाम अत्र न विद्यते गतिर् येषां ते न विद्यते गतिर् येषां ते अगतिकानां गतिः अगतिगतिः तर्हि यत्र अयं समासः अगतिगतिकः वर्तते अतएव अत्र आवृत्त हलन्त्यम् इत्यत्र षष्ठी अनेन सूत्रेण षष्ठी तत्पुरुष समासः क्रियते यतोहि तस्य सूत्रस्य अर्थः वर्तते षष्ठ्यन्ता भिन्नं सुबन्तं समर्थेन सुबन्तेन सह वा समस्यते स च तत्पुरुषः तर्हि अत्र षष्ठ्यन्ता भिन्नं सुबन्तं हल्गसिति तस्य अन्त्यसु इत्यनेन समर्थेन सुबन्तेन सह समासः भवति एवं च समासः सुब्लुक् तदनन्तरम् अत्र स्वादि प्राक्पदिक संज्ञा प्राक्पदिकत्वात् स्वादिकार्यं कृते सति हलन्त्यम् इति सिद्ध्यति तथा च सूत्रस्य अर्थः भवति हल सूत्रस्य अन्त्यम् इत्यादि तर्हि अत्र आवृत्त हलन्त्यं सूत्रे षष्ठी अनेन सूत्रेण षष्ठी तत्पुरुष समासः वर्तते हल सूत्रस्य सिद्धस्य गतिः सिद्धस्य गतिः चिन्तनीया सूत्रे हल सूत्रे भी लिखना श्रीमद्भिः उक्तं यत् हलन्त्यं हल्गी अन्त्यसु इत्यत्र सुप्सुपा इत्यनेन सूत्रेण समासः कर्तुं न शक्यते यतोहि सुप्सुपा तु अगतिगतिकः समासः वर्तते
तर्हि अत्र तु गतिः विद्यते अस्माकं पार्श्वे का गतिः विद्यते इति चेत् तर्हि अत्र सप्तमी समासं परित्यज्य अत्र षष्ठी तत्पुरुषसमासः क्रियते षष्ठी इति सूत्रेण तर्हि तस्य अर्थः वर्तते षष्ठ्यन्ताभिन्नं सुबन्तं समर्थेन सुबन्तेन समस्यते तर्हि हल् गस् अन्त्यसु इत्यत्र षष्ठ्यन्ताभिन्नं समर्थं सुबन्तं वर्तते हल् गस् इति सुबन्तं तस्य अन्त्यसु इत्यनेन साकं भविष्यति समासः हलन्त्यम् इति भविष्यति पुनश्च अर्थः भविष्यति हल् सूत्रस्य अन्त्यं स्यात् तर्हि लकारस्य संज्ञा भविष्यति एवञ्च एवं रीत्या अन्विन्यासदोषस्य परिहारः भविष्यति इति श्रीमद्भिः प्रतिपादितम् तर्हि अस्तु अत्र षष्ठी तत्पुरुषसमासः एव स्वीक्रियते तर्हि एकं परिभाषासूत्रं वर्तते षष्ठीस्थाने योगः इति तर्हि यत् षष्ठ्यन्तं भवति तत्र किम् आगच्छति स्थाने इति पदम् आगच्छति तर्हि यत् षष्ठीस्थाने योगः इति सूत्रेण स्थाने पदस्य उपस्थितिः भविष्यति पुनश्च सूत्रार्थः भविष्यति हलस्थाने जायमानस्य अन्त्यस्य इति संज्ञा भवति इति तर्हि युष्मत् शब्दात् सुप्रत्ययकृतिसुखि उकारस्य इति संज्ञा लोपे च कृते युष्मत् स इति भवति एवञ्च ज्ञे प्रथमयोरम् इत्यनेन सूत्रेण स इत्यस्य स्थाने अमादेशे कृते तत्र हलस्थानिकः अन्त्यः वर्तते मकारः तर्हि तस्य तु इति संज्ञा भविष्यति परन्तु हलसूत्रे घटीभूतः लकारः वर्तते तस्य संज्ञा तु न भविष्यति अतः तथा कथम् इति पदार्थस्य ज्ञानं भविष्यति एवञ्च कथं हल् प्रत्याहारः भविष्यति एवञ्च कथम् अन्विन्यासस्य दोषस्य परिहारः भविष्यति इति अस्माकं प्रश्नः वर्तते श्रीमद्भिः प्रतिपादितं यत् हलन्त्यमिति षष्ठ्यन्तपदगन्तशास्त्रं वर्तते अतः षष्ठीस्थाने इति सूत्रार्थस्थाने इति पदं प्रतिष्ठते अर्थात् षष्ठीस्थाने इति सूत्रस्य अर्थो भवति यत् षष्ठ्यन्तपदगन्तशास्त्रे स्थाने इति पदं प्रतिष्ठते अतः अत्र स्थाने पदम् आगच्छति तर्हि सूत्रस्य अर्थः काल लिखिता अस्ति षष्ठी स्थाने होगा निर्धारितसम्बन्धविशेषः षष्ठीस्थाने योगः भवति तर्हि अर्थः का भवति अत्र सम्बन्धविशेषस्य निर्धारणं नास्ति अतः स्थाने इति पदं सूत्रस्य सामान्य अर्थः का भवति षष्ठी स्थाने हल एवं च अन्ते तेन सह अवयवै भावसु उत्तरकोटौ वर्तते अतः सम्बन्धविशेषस्य निर्धारणं नास्ति अतः स्थाने इति पदम् आगच्छति इति श्रीमद् तर्हि सूत्रस्य अर्थः भवति हलस्थाने षष्ठी स्थाने होगा सूत्र से को अर्थ अनिर्धारितसम्बन्धविशेषः षष्ठीस्थाने योगः भवति अर्थात यत्र सम्बन्धविशेषस्य निर्धारणं न भवति तत्र स्थाने इति पदम् उपतिष्ठते अतः सम्बन्धविशेषस्य निर्धारणं नास्ति अतः स्थाने पदम् इति आगच्छति तर्हि हलन्त्यम् इति सूत्रस्य अर्थः भवति यत् हलस्थाने जायमानस्य अन्तस्य संज्ञा भवतु इति एवञ्च स्थाने इति प्रतिष्ठते वा स्थानमिति स्थाने स्थाने गुरुजी यदा कदापि पाठयन्ति तदा स्थाने इति लिखितं किम् अस्ति किं स्थानम् इत्युक्ते स्थानपदार्थः अस्ति स्थाने आगच्छति वा स्थानं तत्र आशयः का अस्ति स्थानपदार्थनिरूपितः सम्बन्धः सत्यता अस्ति इति तस्य तात्पर्यमस्ति क्या तत्र स्थाने इत्यत्र निरूपितत्वं सत्यं यथा स्वीकर्तव्यं तर्हि स्थाननिरूपितसम्बन्धः सत्यता इति तस्य आशयः तर्हि स्थानम् इत्यस्यापि तदेव तात्पर्यमस्ति स्थानम् इत्यस्य किं तात्पर्यम् इति जानीमः तर्हि सूत्रस्य अर्थः भवति हलस्थाने जायमानस्य अन्त्यस्य संज्ञा स्यात् एवं रीत्या तर्हि युष्मत् शब्दात् सूत्रस्थे सति सकारोत्तरवर्तिनः संज्ञा रूपेण सति सकारस्य स्थाने नि प्रत्ययः सूत्रेण अमादेशेन सति हलस्थाने जायमानस्य अन्त्यस्य लकारस्य संज्ञाकरणेपि हकारोत्तरवर्तिनः लकारस्य संज्ञाभावात् अत्र अन्यन्यास पदार्थस्य ज्ञानं न भवति अतः अन्यन्यासदोषस्य वारणं न भविष्यति अर्थात् यत्र षष्ठी भवति यतो हि परिभाषायाः नियमः एव भवति यत्र अनियमः भवति तत्रैव परिभाषायाः प्रवृत्तिः भवति तर्हि षष्ठी स्थाने होगा इति षष्ठ्यर्थविशेषस्य निर्धारणाय एकस्य सूत्रस्य प्रवृत्तिः भवति तर्हि षष्ठ्यर्थ सम्बन्धविशेषस्य निर्धारणं कुत्र भवति यत्र सम्बन्धविशेषस्य निर्धारणं न भवति तत्रैव एतस्य प्रवृत्तिः भवति इति तु नियम परिभाषा स्वभावात् एषः अर्थः आगच्छति यत्र सम्बन्धविशेषस्य निर्धारणं न भवति तत्र किं भवति षष्ठी किं भवति षष्ठी स्थाने योगा भवति षष्ठी स्थाने योगा सति भवति स्थाने योगा इत्यस्य किं तात्पर्यं स्थान पदार्थ योगिका षष्ठी भवति संबंधाधिका षष्ठी भवति तस्य तात्पर्यं ठीक है सा षष्ठी किं भवति स्थाने योगा षष्ठी भवति स्थाने योगा इत्यस्य किं तात्पर्यं स्थान पदार्थ निरूपित संबंधाधिका षष्ठी भवति इति तस्य तात्पर्यं तर्हि स्थाने योगा षष्ठी भवति
स्थाने पदमागच्छति स्थानं पदमागच्छति इति तत्र तात्पर्यं नास्ति। क्या ज्ञातं न वा? सूत्रं किं वदति? अन्यो सा षष्ठी स्थाने योगा बुद्ध्या। सा षष्ठी कीदृशी भवति? स्थाने योगा षष्ठी भवति। स्थाने योगा इत्यस्य तात्पर्यं स्थान पदार्थ निरूपित संबंधात्मिका षष्ठी भवति। क्या? तर्हि सकारस्य स्थाने जायमानस्य अव्ययस्य अन्त्यस्य मकारस्य संज्ञाकरणे अकारोत्तरवर्तिनः लकारस्य संज्ञा न जाता, अतः अन्योन्यासः दोषः पदार्थस्य सिद्धि न भविष्यति, पदार्थस्य ज्ञानं नास्ति। अतः अन्योन्यासः दोषः तदवस्थः। तदा उच्यते हलन्त्यमिति संज्ञाशास्त्रं वर्तते, एवं च षष्ठीस्थाने योग इति परिभाषाशास्त्रं वर्तते। संज्ञाशास्त्रस्य परिभाषाशास्त्रस्य च विद्युपकारकत्वेन परार्थत्वं वर्तते। अतः ईदृशे विषये एकः जन्य न्यायः वर्तते। गुणानां च परार्थत्वात् असम्बन्धः समत्वात्, अर्थात् स्यात्। गुणानां च परार्थत्वात् असम्बन्धः समत्वात् स्यात्, अर्थात् अस्य आशयः वर्तते यत् परार्थमूलक गुणभूतत्व विशिष्टानां समत्वात् परस्पर संबन्धः न भविष्यति। अर्थात् अत्र संज्ञाशास्त्रस्य परिभाषाशास्त्रस्य च विद्युपकारकत्वेन परार्थत्वं वर्तते। परार्थत्वात् तयोर्मध्ये गुणीभूतत्वं वर्तते। यतः अनयोः श्रुतयोः मध्ये गुणीभूतत्वं वर्तते, अतः अनयोः श्रुतयोः समत्वं वर्तते। अतः समत्वात् तयोः मध्ये सम्बन्धः नैव भविष्यति, अर्थात् उपकार्य उपकारभावसम्बन्धः न भविष्यति। अत्र अस्य तात्पर्यं वर्तते हलन्त्यम् इत्यस्मिन् सूत्रे षष्ठस्थाने योग इत्यस्मात् सूत्रस्थाने इति पदं नैव आगच्छति। एवं च अथ च येन अपरः उपायः वर्तते, येन उपायेन षष्ठस्थाने इति सूत्रस्य प्रवृत्तिरेव नैव भविष्यति। यतोहि षष्ठस्थाने योग इति सूत्रस्य अर्थः वर्तते यत्र अनिर्धारित यत्र संबंध विशेषस्य निर्धारणं न भविष्यति तत्र स्थाने इति पदम् आगच्छति, न भवति तत्र स्थाने पदम् उपतिष्ठते। अत्र तु संबंध विशेषस्य निर्धारणम् अस्ति। कथम् इति चेत् अन्त्यशब्दस्य अर्थः भवति अन्त्यावयवः। अतः एकः नियमः वर्तते, अवयववाचकपदस्य व्यवहारे षष्ठ्यर्थः अवयवावयवभावसम्बन्धः। अत्रापि अन्तिमशब्दः अन्त्यावयववाचकः, अतः अत्र तस्य समव्यारो अस्ति। अतः अल्पदुत्तरषष्ठ्यर्थः अवयवावयवभावसम्बन्धः भवति। अतः अत्र षष्ठ्यर्थस्य संबन्धविशेषस्य निर्धारणम् अस्ति। अतः यथा भूतबुधाया गुहा इत्यत्र गुहपदोत्तरषष्ठ्यर्थः अवयवावयवभावसम्बन्धः भवति, तत्र उपधापदं वदति, उपधा इत्यस्य अर्थः भवति अवयवावयवः। अतः तत्र यथा अवयवः उपधा इत्यस्य अर्थः अवयवः, अतः उपधापदस्य समव्याहारे यथा गुहपदोत्तरषष्ठ्यर्थः भवति तद्वत् अत्रापि अन्तिम शब्दः अन्त्यावयवः, अतः तस्य समव्याहारे पदोत्तरषष्ठ्यर्थः अवयवावयवः। तर्हि अत्र सम्बन्धविशेषस्य निर्धारणं जातम्, अतः तस्य सूत्रस्य प्रवृत्तिः न भवति। अतः सूत्रस्य अतः हलस्थाने जायमानस्य अन्तस्य संज्ञा भवति इति सूत्रस्य अर्थः नैव भविष्यति। अतः सूत्रस्य अर्थः भवति हलः अन्त्यस्य संज्ञा भवतु, एवं रीत्या लकारस्य संज्ञा भवति। अतः इतरार्थं ज्ञानानन्तरम् अन्यन्यासस्य दोषस्य वारणं भविष्यत्येव, न कोऽपि दोषः। अत्र श्रीमद्भिः उक्तं यत् अत्र हलन्त्यम् इत्यत्र स्थाने इति पदं नोपतिष्ठते, यतोहि अत्र षष्ठी स्थाने योग इदं परिभाषासूत्रं वर्तते। अतः परिभाषासूत्रं विधिसूत्रस्य कारको भवति। एवं च हलन्त्यम् इदं शास्त्रं संज्ञासूत्रं वर्तते। एवं च संज्ञासूत्रमपि विधिसूत्रस्य कारकं भवति। तर्हि अत्र संज्ञा एवं च परिभाषासूत्रयोः मध्ये परार्थं भवति। एवं च परार्थत्वात् अत्र अनयोः मध्ये गुणीभूतत्वं वर्तते। एवं च अत्र एकः न्यायः वर्तते यत् गुणानां च परार्थत्वात् अनयोः परार्थत्वं भवति, परार्थत्वात् गुणीभूतत्वं वर्तते। एवं च अत्र गुणानां च परार्थत्वात् असम्बन्धः समत्वात् स्यात्। तर्हि अस्य अर्थः वर्तते परार्थत्वमूलं गुणीभूतत्वविशिष्टानां समत्वात् असम्बन्धः भवति।
तर्हि यत्र अनयोः अत्र गुणीभूतत्वं वर्तते, गुणीभूतत्वात् समत्वं वर्तते, तथा समत्वात् असम्बन्धः भवति। अर्थात् अत्र षष्ठी स्थाने योगा एवं च हलन्त्यम् अनयोः सूत्रयोः मध्ये उकार उकारभावः नास्ति, अतएव अत्र स्थाने इति पदं नोपतिष्ठते। तस्मात् हल स्थाने जायमानस्य अन्तस्य इच्छात् इति इत्यर्थोऽपि नोपलभ्यते। अथ च अत्र अपरोऽपि उपायः वर्तते यत् अत्र षष्ठी स्थाने योगा अत्र अस्य अर्थः वर्तते यत् सम्बन्धविशेषस्य निर्धारणं नास्ति तत्र स्थाने इति पदम् उपतिष्ठते, किन्तु अत्र हलन्त्यम् इत्यत्र यः हलपदोत्तर षष्ठी वर्तते तस्य सम्बन्धस्य निर्धारणं वर्तते, यतोहि तत्र अन्ते इति शब्दः वर्तते, अन्तशब्दस्य अर्थः अन्तावयवः इति। तर्हि यत्र एवं च नियमः वर्तते यत् अवयववाचकपदसंविभ्याहारे षष्ठ्यर्थावयवः अविभावः, यथा दूधुधाया गोहा इत्यत्र यः गोपदोत्तर षष्ठी वर्तते तस्यापि अर्थः अवयवाविभावः वर्तते, यतोहि तत्र अवयववाचकं बुधा इति पदं वर्तते, तद्वदेव अत्रापि अत्र अवयववाचकम् अन्त इति पदं वर्तते, अतः अत्रापि सम्बन्धविशेषस्य निर्धारणं वर्तते। अतएव अत्र षष्ठी स्थाने योगास्मात् सूत्रात् स्थाने पदं नोपतिष्ठते। अतः अत्र समासे कृते सूत्रस्य अर्थः भवति हल सूत्रस्य अन्त्यमिति स्यात्, तर्हि पदार्थज्ञानं भवति। तदनन्तरम् अत्र हल अन्त्यमिति सूत्रस्य वाक्यार्थबोधो भवति, एवं च अक् अच् इत्यादि प्रत्याहाराणां सिद्धिः भविष्यति। तत्र उच्यते मया अत्र सम्पूर्णस्य हल अन्त्यमिति सूत्रस्य आवृत्तेः आवश्यकता नास्ति, इतोपि लघुभूतः उपायः वर्तते यत् अत्र हलन्त्यम् इत्यत्र हल् इति एकदेशस्य आवृत्तिः क्रियते, एवं च अत्र हल् हलन्त्यम् इति भवति। तर्हि हल् इत्यत्र हस्यला हल् अत्र अस्मिन् विग्रहे हल्गस्लासु इत्यत्र षष्ठी अनेन सूत्रेण षष्ठी हागस्लासु इति एतत् षष्ठी अनेन सूत्रेण षष्ठी तत्पुरुषसमासः क्रियते, एवं च अत्र षष्ठ्यर्थः सामीप्यं स्वीक्रियते, तथा च हल् इत्यस्य अर्थः भवति हस्य समीपः लकारः इति स्यात्। तर्हि अत्र हल् इति चतुर्दशतमे सूत्रे हल् इत्यत्र हस्य समीपः लकारः विद्यते, तर्हि अत्र लकारस्य संज्ञा भवति, तर्हि पदार्थज्ञानं भवति, एवं च पदार्थज्ञानानन्तरम् अत्र हल् इति प्रत्याहारस्य सिद्धिः भवति। तर्हि हलन्त्यम् इति सूत्रस्य वाक्यार्थबोधो भवति, तेन अक् अच् इत्यादि प्रत्याहाराणां सिद्धिः भवति। तर्हि कथम् इति हलन्त्यम् इति सम्पूर्णस्य सूत्रस्य आवृत्त्या अन्योन्यास्य दोषस्य वारणं क्रियते इति मदीया जिज्ञासा। एवं च तत्र श्रीमता भट्टोजिलिखितेन मूले लिखितं वर्तते यत् स्यादेतत् हल् इति एकदेशस्य तन्त्रावित्येकशेषान्यतममस्तु हस्यला हल् इति हस्य हस्यला च इति व्याख्यास्यते सामीप्यं षष्ठ्यर्थः इति। हल् इति एकदेशस्य आवृत्तिः क्रियते, हलन्त्यम् इत्यत्र हल् इति एकदेशस्य आवृत्ति कृते हल् हलन्त्यम् इति भविष्यति। आवृत्तिभूत हल् इत्यत्र हस्यला इति समासः वर्तते। हलन्त्यम् इत्यत्र हल् इत्यस्य श्रीमद्भिः उक्तं यत् अन्योन्यास्य दोषवारणाय हलन्त्यमिति समग्रस्य सूत्रावृत्तेः आवश्यकता नास्ति, अभी तो हल् इति एकदेशस्यैव आवृत्तिः क्रियते, तदा हल् हलन्त्यमिति भविष्यति। आवृत्तिभूते हल् इत्यत्र हस्यला इति षष्ठीतत्पुरुषसमासः क्रियते, सामीप्यं षष्ठ्यर्थः स्वीक्रियते, तदा हल् इत्यस्य अर्थः भविष्यति हासमीपवर्तिनः लकारः, हासमीपवर्तिनः लकारस्य संज्ञा भवति इति। एवं च हल् समीपवर्ति लकारः वर्तते हल् इति चतुर्दशं सूत्रे इत्यत्र, अतः लकारस्य संज्ञा भविष्यति, बोधः भविष्यति, पुनश्च अन्योन्यस्य दोषस्य वारणं भविष्यति। तर्हि लघुभूत उपायनेन भविष्यति। एवं च इदं सर्वं मनसि कृत्यैव तत्र श्रीमता भट्टोजीदीक्षितेन प्रौढमनोरमायां मूले एव लिखितं यत् स्यादेतत् हल् इति एकदेशस्यैव तन्त्रावृत्त्येकशेषान्यतममस्तु हस्यला च इति व्याख्यास्यते, एवं च सामीप्यं षष्ठ्यर्थः इति। तर्हि अस्य प्रश्नस्य समाधानम् अस्माभिः क्रियते, परन्तु अत्र मध्ये एव एका जिज्ञासा भवति यत् श्रीमता भट्टोजीदीक्षितेन तत्र हल् इति एकदेशस्य तन्त्रावृत्त्येकशेषान्यतममस्तु इत्यत्र अन्यतम शब्दस्य प्रयोगः कृतः। तर्हि अन्यतम शब्दस्य प्रयोगः तत्रैव भवति यत्र समानफलक अनेकेषां मध्ये एकस्य निर्धारणं करणीयं वर्तते। अत्र अनेकेषां समिव्यवहारः तु वर्तते, परन्तु समानफलक अनेकेषां समिव्यवहारः नास्ति, यतोहि तंत्र एवं च एकशेषः वक्तुः कृते यानी वक्तुः बोधाय वर्तते, एवं च आवृत्तिः बोधो बोधाय वर्तते, अतः अत्र समानफलक अनेकेषां समिव्यवहारः नास्ति, तर्हि कथमत् अन्यतम शब्दस्य प्रयोगः संगच्छते इति मदीया मध्ये जिज्ञासा वर्तते।
श्रीमद्भि प्रतिपादनं यत् श्रीमता भट्टोदीक्षितेन लिखितं यत् हरितेकदेशस्य तन्त्रात्मकशेषान्यतमम् वस्तु अत्र अन्यतमशब्दस्य प्रयोगः कृतः परन्तु अन्यतमशब्दस्य प्रयोगः तत्रैव भवति यत्र समानफलत् अनेकेषां समभ्यारो अस्ति अर्थात् समानफलत् अनेकेषां मध्ये एकस्य निर्धारणं भवति तत्रैव अन्यतमशब्दस्य प्रयोगः भवति अतः उच्चारयति तन्त्रैकशेषान्यतरोच्चारणम् एवं च बुद्धुः आवृत्य एव इति रीत्या अतः समानफलकं नास्ति विरुद्धफलं भिन्न भिन्न फलं वदति अर्थात् विरुद्धफलं वदति अतः अन्यतमशब्दः योजितः तदा अतः अन्यतमशब्दस्य को अभिप्रायः इति प्रश्ने शब्दरत्नकारः वदति यत् यद्यपि ईदृशे विषये अर्थात् विरुद्ध अनेकार्थक पदानां समव्यवहार विषये उच्चारयितुः तन्त्रैकशेषान्यतरोच्चारणं बुद्धस्तु आवृत्य एव इति लोके सर्वान् वौसिद्धा या व्यवस्था वर्तते तादृश्याः व्यवस्थायाः सत्ता वर्तते इति बोधनाय दीक्षितमहोदयेन अन्यतमशब्दस्य प्रयोगः कृतः अतः अन्यतमशब्दः सङ्गच्छत्येव संगच्छत्येव नहीं संगच्छत एव अत्र श्रीमद्भिः उक्तं यत् अन्यतम शब्दस्य किं तात्पर्यं तत् शब्दरत्नकारः स्वयमेव लिखति यत् यद्यपि ईदृशे विषये त्रयत्र अत्र अन्यतम शब्दस्य एतादृशी व्यवस्थायाः द्योतनाय अन्यतर शब्दस्य प्रयोगः करणीयः यतो हि अत्र भाष्यकारेण प्रत्यर्थं शब्दाः अविनिवेशः इत्यत्र अन्यथा शब्दस्य प्रयोगः अन्यतर शब्दस्य किमर्थं यतो हि तत् प्रत्यर्थं शब्दाः अविनिवेशः यतो तत् एकशेषस्य प्रत्याख्यानं तो यत्र प्रत्यर्थं शब्दाः अविनिवेशः इत्यत्र केन सन्ति अनेकेषां प्राप्तिः अनेकेषां व्यवहारो नास्ति यतो हि तत्र प्रत्यर्थं शब्दाः अविनिवेशः इत्यत्र अर्थान् प्रति इति विग्रहं मत्वात्र भाष्यकारेण एकशेषस्य प्रत्याख्यानं कृतं तर्हि अत्र वक्तुः कृते अत्र आवृत्त्या बोधो भवति एवं च अत्र वक्तुः कृते तु अत्र तन्त्रेण बोधः भवति एवं च अत्र बोधो कृते आवृत्त्या बोधः भवति तर्हि अत्र अनेकेषां व्यवहारः नास्ति तर्हि अत्र कथं भट्टोजीदीक्षितेन अन्यतम शब्दस्य प्रयोगः कृतः तर्हि अन्यतम शब्दस्य कथं संगतिः भवति इति मदीया जिज्ञासा श्रीमद्भिः पृष्टं यत् अन्यतम शब्दस्य प्रयोगः तत्रैव भवति यत् अनेकेषां समव्यवहारः भवति अत्र एकशेषस्य प्रत्याख्यानं वर्तते अतः द्वयोः एव समव्यवहारः अत्र अस्ति यतः द्वयोर्मध्ये एकस्मिन् निर्धारणे तु अन्यतर शब्दस्य प्रयोगः भवति अन्यतम शब्दस्य प्रयोगः न भवति तर्हि कथम् अत्र अन्यतम शब्दस्य प्रयोगः कृतः इति श्रीमतां प्रश्नः वर्तते अत्र उच्यते अस्तु नाम तत्र एकशेषस्य भाष्यकारेण प्रत्याख्यानं कृतं परन्तु सर्वथा प्रत्याख्यानं न कृतं यतो हि भाष्यकारेण तत्र सर्वादीनि सर्वनामानि इत्यत्र सर्वनामानि इत्यत्र एकशेषः स्वीकृतः वर्तते तर्हि बोधः तु आवृत्तैः भवति इति रीत्या सर्वादीनि सर्वनामानि इति भवति एकं सर्वनामानि इति पदं सर्वादीनि इत्यत्र विशेषणं भवति तर्हि सर्वार्थवाचकानि सर्वादीनि अपरश्च सर्वादीनि अपरं सर्वादीनि इति पदं संज्ञासु इत्यत्र अन्वयति तदा सर्वार्थवाचकानि सर्वादीनि सर्वनाम संज्ञानेषु इति भवति अतः अत्र असहविवक्षायां नाम असहविवक्षा नास्ति यतो हि एक धर्मावच्छिन्ने एक धर्मावच्छिन्नस्य एक धर्मावच्छिन्नेन नास्ति अपितु भिन्न भिन्न धर्मावच्छिन्नेन वर्तते अतः सहविवक्षा नास्ति अपितु असहविवक्षा वर्तते तर्हि असहविवक्षायामपि एकशेषः वर्तते श्रीमता भाष्यकारेण स्वीकृतः वर्तते परन्तु शास्त्रमात्र प्रक्रियोपयोगी एव सः एकशेषः वर्तते इति रीत्या सर्वथा एकशेषस्य प्रत्याख्यानं नास्ति अतः एकशेषस्यापि सत्ता वर्तते अतः अनेकेषामत्र समव्यवहारः वर्तते तर्हि अन्यतम शब्दस्य प्रयोगः संगच्छते इति नमो ठीक है लास्ट में आ जाएंगे नमः सभाभ्यः सभापतिभ्यश्च तत्र कर्तृकर्मणो कृति इति सूत्रम् अधिकृत्य किञ्चित् प्रस्तौमि द्विपदात्मकम् इदं सूत्रं कर्तृकर्मणो इति सप्तम्यन्तं पदं वर्तते कृति इत्यपि सप्तम्यन्तं वर्तते कर्तृकर्मणो इत्यत्र शेषित्यस्य षष्ठीशेषणेन शेषित्यस्य निवृत्तिः आगच्छति एवञ्च सूत्रस्य अर्थः भवति कृदन् तत्र अग्रे सिद्धान्तरूपेण अत्र वर्तते किल प्रथममेव
तर्हि अस्य सूत्रस्य अर्थः वर्तते कृदन्त तदादिघटितवाक्यप्रयोगे सति कृत् प्रकृत्युपस्थाप्य या क्रिया तादृशक्रिया निरूपितानुक्तकर्तृत्वकर्मत्वे तदन्यतर विशिष्टो यो अर्थः तदर्थ प्रतिपादकं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् कर्तरि कर्मणि च अर्थे षष्ठी विभक्तिर्भवतु इति। तर्हि शेषे निवृत्ति आगता न नास्ति। तत्र उच्यते यदि अत्र षष्ठी शेषितेन शेषे पदस्य निवृत्तिः कथं न आगच्छति तर्हि उच्यते यदि अत्र शेषे इति पदस्य निवृत्तिः आगच्छति चेत् तर्हि शेषत्वविवक्षायां षष्ठी तु षष्ठी शेषे अनेनैव सूत्रेण सिद्धा वर्तते अतः पुनः तर्हि अत्र इदं सूत्रं शेषत्व व्यर्थं भविष्यति अतः एतत् सूत्रारम्भ सामर्थ्यात् ज्ञायते यत् तत्र षष्ठी शेषे अनेन शेषे पदस्य शेषे इत्यस्य निवृत्तिः न आगच्छति एवञ्च यदि शेष इत्यस्य निवृत्तिः आगच्छति एवञ्च शेषत्वविवक्षायां कर्मणि षष्ठी भविष्यति तथापि पुनः तत्र षष्ठी शेषेत्यनेन तत्रापि कर्मणि शेषत्वविवक्षायां षष्ठी सिद्धा वर्तते अतः पुनः इदं सूत्रं व्यर्थं भविष्यति व्यर्थं सत् ज्ञापयति यत् अनेन सूत्रेण षष्ठ्याः विधानम् एव भवति न तु लुक् अर्थात् लुक् प्रयोजकीभूतः समासः न भवति इति। यदि शेषे इत्यस्य निवृत्तिः क्रियते तथापि यस्य सूत्रस्य क्रियते वैयर्थ्यं नास्ति तस्मात् सूत्रं सार्थकं वर्तते यह षष्ठी एव न तल्लुक् इति ज्ञापनार्थं वर्तते न तु व्यर्थं वर्तते। पुनः उच्यते नास्ति भो अनेन सूत्रेण यह षष्ठी एव न तु तल्लुक् इति ज्ञापनं न भविष्यति यतोहि एकं वार्तिकं वर्तते कृतियोगा षष्ठी समस्यते कृत् प्रत्ययस्य योगेदं वार्तिकं षष्ठी समासः क्रियते चेत् तर्हि कृत् प्रत्ययस्य योगे तु षष्ठी समासः भविष्यति यः समासः एव न भविष्यति यतोहि ज्ञापनं वर्तते यः षष्ठी एव न तु तल्लुक् अर्थात् लुक् प्रयोजकीभूतः यत् समासः स न भवति तस्मात् तत्र समासः न भविष्यति तस्मात् इदं कृतयोगा षष्ठी समस्यते इति वार्तिकं व्यर्थं भविष्यति व्यर्थं सत् ज्ञाप्यते यत् अनेन सूत्रेण कर्तृकर्मणो कृति इति सूत्रेण इह षष्ठी एव न तु तल्लुक् इति ज्ञापनं न कर्तुं शक्यते न ज्ञापनं न भविष्यति इति। तर्हि सूत्रस्य अर्थः वर्तते कृदन्तदादिकृतवाक्यप्रयोगे सति कृत् प्रकृत्युपस्थाप्य या क्रिया तादृशक्रिया निरूपितानुक्तकर्तृत्वकर्मत्वे तदन्यतर विशिष्टो यो अर्थः तदर्थवाचकं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् कर्तरि कर्मणि च अर्थे षष्ठी विभक्तिर्भवति इति। तर्हि कृष्णस्य कृतिः इत्यत्र शेषे इत्यस्य निवृत्तिः नागच्छति। पुनः तर्हि अस्य उदाहरणं वर्तते कृष्णस्य कृतिः यत् कर्तृत्वविवक्षायां षष्ठ्या उदाहरणं वर्तते कर्तरि अर्थे कृष्णस्य कृतिः इति एवञ्च कर्मणि षष्ठ्या उदाहरणं वर्तते जगतः कर्ता कृष्ण इति। कृष्णस्य कृतिः इत्यत्र कृत् प्रत्ययः वर्तते कृति इत्यत्र क्तिन् प्रत्ययः कृदन्त तदादि कृति इति कृदन्त तदादिघटितवाक्यप्रयोगः कृष्णस्य कृति इति वाक्यप्रयोगः तत्र कृत् प्रत्ययः क्तिन् प्रत्ययः कृत् प्रत्ययस्य प्रकृतिः क्रि धातुः तादृश प्रकृत्युपस्थाप्या या क्रिया उत्पत्त्यनुकूल व्यापारात्मिका क्रिया तादृश क्रिया निरूपितानुक्त कर्तृत्व विशिष्टो अर्थः कृष्णार्थः तदर्थ प्रतिपादकं यत् प्रातिपदिकं कृष्ण इति प्रातिपदिकं तस्मात् कृष्ण इति प्रातिपदिकात् कर्तरि अर्थे षष्ठी विभक्तिः भविष्यति चेत् तर्हि कृष्णस्य कृतिः इति प्रयोगस्य सिद्धिः भविष्यति। एवञ्च जगतः कर्ता कृष्णः इत्यत्र कृत् प्रत्ययः तृष् प्रत्ययः कृदन्तदादिः कर्ता इति कृदन्तदादिकृतवाक्यप्रयोगः जगतः कर्ता कृष्णः इति वाक्यप्रयोगः तत्र कृत् प्रत्ययः वर्तते तृष् प्रत्ययः तस्य प्रकृतिः वर्तते क्रि धातुः तादृश प्रकृत्युपस्थाप्य या क्रिया उत्पत्त्यनुकूल व्यापारात्मिका क्रिया मूल त्रिचौत्यनेन भवति कृति इत्यत्र क्तिन् प्रत्ययः स्त्रियां क्तिन् एवञ्च अत्र तो कृदन्तदादिघटितवाक्यप्रयोगः जगतः कर्ता कृष्ण इति वाक्यप्रयोगः तत्र कृत् प्रकृत्युपस्थाप्या या क्रिया उत्पत्त्यनुकूल व्यापारात्मिका क्रिया तादृश क्रिया निरूपितानुक्तकर्मत्व विशिष्टो अर्थः जगदर्थः तदर्थवाचकं प्रातिपदिकं वर्तते जगत् इति प्रातिपदिकं तस्मात् कर्मणि अर्थे षष्ठी विभक्तिः भविष्यति। तर्हि जगतः कर्ता कृष्ण इति प्रयोगस्य सिद्धिः भविष्यति। पुनः उच्यते अत्र
कर्तृकर्मणो इत्यत्र सप्तमी वर्तते औपश्लेषिक सप्तमी वर्तते चेत् तर्हि अत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यनेन अव्यवहिते पूर्वस्य इति पदद्वयम् आगच्छति कर्तृकर्मणो कृते इत्यस्मिन् सूत्रे कृति अत्र किम् अस्ति सप्तमी अस्ति कर्तृकर्मणो इत्यत्र कृति इत्यत्र सप्तमी नास्ति अस्ति तर्हि सप्तमी का सप्तमी वर्तते अपश्लिष्टा का सप्तमी सति सति तर्हि वदति भवान् अपश्लिष्टाधिकरण सप्तमी अस्ति किं वदति कर्तृकर्मणो कृति इत्यत्र कुत्र सप्तमी अस्ति यदि अत्र औपश्लेषिका सप्तमी स्यात् तदा तस्य प्रवृत्तिः भविष्यति एवं कीर्ति कृति इत्यत्र एवञ्च तर्हि यदि तर्हि अस्य सूत्रस्य प्रवृत्तिः भविष्यति तस्मिन् इति निर्दिष्टे पूर्वस्य इति तर्हि सूत्रस्य अर्थः भविष्यति कृदन् तदादिघटितवाक्यप्रयोगे सति कृदन् तदादेः पूर्वं कर्तृत्व कर्मत्व विशिष्टो यो अर्थः तदर्थ प्रतिपादकं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् कर्तरि कर्मणि अर्थे षष्ठी विभक्ति भविष्यति चेत् तर्हि कृष्णस्य कृति इत्यत्र कृदन् तदादिघटितवाक्यप्रयोगः कृष्णस्य कृति इति वाक्यप्रयोगः तत्र कृदन् तदादेः पूर्वं वर्तते कर्तृत्वविशिष्टो अर्थः कृष्णार्थः तदर्थप्रतिपादकं वर्तते कृष्ण इति प्रातिपदिकं तस्मात् कर्तरि अर्थे षष्ठी विभक्ति भविष्यति तर्हि कृष्णस्य कृति इति उदाहरणम् अस्य प्रयोगस्य सिद्धिः भविष्यति एवञ्च जगतः कर्ता कृष्ण इत्यत्रापि कृदन् तदादिघटितवाक्यप्रयोगः समस्या कुत्र अस्ति किन्तु कृतिः कृष्णस्य एवञ्च कर्ता जगतः कृष्ण अत्र षष्ठीविभक्ति न भविष्यति यतोहि अत्र कृदन् तदादिघटितवाक्यप्रयोगः कृतिः कृष्णस्य इति तत्र कृदन् तदादेः पूर्वं शब्दः एव नास्ति कोऽपि तर्हि तत्र कर्तृकर्मवाचकः शब्दः एव नास्ति तस्मात् तत्र कृष्ण इति प्रातिपदिकात् षष्ठीविभक्ति न भविष्यति एवञ्च कर्ता जगतः कृष्णात्रापि कृदन् तदादि वर्तते कर्ता इति तस्मात् पूर्वः शब्दः नास्ति कर्तृत्वकर्मत्व विशिष्टः तस्मात् तत्रापि षष्ठीविभक्ति न भविष्यति तस्मात् अत्र कृति इत्यत्र सति सप्तमी वर्तते यस्य च भावेन भावलक्षणम् इत्यनेन न तु औपश्लेषिकाधिकरण सप्तमी वर्तते तर्हि तस्मात् सूत्रस्य अर्थः वर्तते कृदन् तदादिघटितवाक्यप्रयोगे सति कृत्प्रकृत्युपस्थाप्य या क्रिया तादृशक्रिया निरूपितानुक्तकर्तृत्वकर्मत्वेतर विशिष्टो अर्थः तदर्थप्रतिपादकं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् कर्तरि कर्मणि च अर्थे षष्ठी विभक्ति भवतु इति अर्थः स्वीकार्य स्तोकं पाकः किम् सप्तमी अस्ति कृति इत्यत्र अस्तु वदतु अग्रे किमस्ति पाकः स्तोकं पाकः इत्यत्र षष्ठ्यापत्तिः वर्तते कथं यतोहि कृदन् तदादि वर्तते पाकः इति कृदन् तदादि घटितवाक्यप्रयोगः स्तोकं पाकः इति तत्र कृत् प्रत्ययस्य प्रकृतिः पच धातुः तादृश प्रकृत्युपस्थाप्या या क्रिया विक्लिप्त्यनुकूल व्यापारात्मिका क्रिया तादृश क्रिया निरूपितानुक्त कर्मत्व विशिष्टो अर्थः स्तोक इति अर्थः तस्मात् स्तोक इति प्रातिपदिकात् षष्ठी विभक्ति भविष्यति चेत् तर्हि स्तोकं पाकः इत्यत्र षष्ठ्यापत्तिः वर्तते तर्हि उच्यते नास्ति भवत्र षष्ठी न भविष्यति यतोहि अत्र धात्वर्थे भेदेन अन्वयो भवति तर्हि एकः नियमः वर्तते सहचरितः सहचरितयोः सहचरितस्यैव ग्रहणम् इति नियमात् यथा कर्तुः धात्वर्थे भेदेन अन्वयो भवति तद्वदेव कर्मस्यापि कर्मणापि धात्वर्थे भेदेन अन्वयो भवति यथा जगतः कर्ता कृष्ण इत्यत्र जगद्रूपकर्मस्य कर्मणः जगद्रूपकर्मणः धात्वर्थे उत्पत्तौ भेदेन अन्वयो भवति तथा च तत्र शाब्दबोधः भवति जगत्कर्मकम् उत्पत्त्यनुकूलव्यापाराश्रयः कृष्णः इति किन्तु स्तोकं पाकः इत्यत्र तु स्तोक इति कर्मणः धात्वर्थे विक्लितौ अभेदेन अन्वयो भवति तत्र शाब्दबोधः भवति स्तोकाभिन्नं विक्लिति स्तोकाभिन्ना या विक्लिति तदनुकूलो व्यापारः इति तस्मात् तत्र तु अभेदेन अन्वयः एव न भवति कर्मणः धात्वर्थे तस्मात् तत्र षष्ठी विभक्ति न भवति
नास्ति दोषः भेदेन अन्वयी करते भेदेन अन्वयी कर्म क्रियते। कर्तृसाहचर्यात् धात्वर्थे क्रियते धात्वर्थे भेदेन अन्वयी अन्वयी कर्म क्रियते। अन्वयी क्रियते इत्युक्त्वा अहं सर्वदा सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अत्र सभायां समुपस्थितान् गुरुचरणान् प्रणम्य एवञ्च सर्वान् छात्रान् साधूंश्च यथायोग्यं प्रणम्य गतसभायां मया इदुदुपधस्य चाप्रत्यस्य इति सूत्रविषये किञ्चित् निवेदितम्। तच्चेदं विसर्जनीयस्य इति पदस्य अप्रत्यस्य इति पदेन साकं समानाधिकरण्येन अन्वये कृते सत्त्वापत्ति दोषः वर्तते। कथमिति चेदुच्यते समानाधिकरण्येन अन्वये कृते सूत्रस्य अर्थः भवति इकारोकारोपधक समुदायावयवः यः विसर्गः प्रत्ययरूपी विसर्ग भिन्नो यः विसर्गः तस्य सत्वं स्यात् कुपोः परयोः। तर्हि कविभिः इत्यत्र इकारोपधक समुदायावयवः विसर्गः वर्तते एवञ्च प्रत्ययरूपी विसर्ग भिन्नो विसर्गः अपि वर्तते, अतः सत्वं प्राप्तं वर्तते। ततः अग्रे उच्यते समानाधिक अप्रत्ययस्य इति पदस्य विसर्जनीयस्य इति पदेन साकं समानाधिकरण्येन अन्वये दोषः वर्तते, किन्तु तथापि संभवति समानाधिकरण्ये वैयधिकरण्यस्य कल्पना न्याय्यते रीत्या अस्माभिः समानाधिकरण्ये नैव अन्वयः क्रियते। दोषस्य वारणं च इत्थं प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्मिन् सूत्रे प्रथम प्रत्ययग्रहणं गर्थं सद्बोधयति प्रत्यावयवेपि प्रत्ययत्वव्यवहारः। कथमिति चेदुच्यते प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्मिन् सूत्रे प्रथम प्रत्ययग्रहणस्य आवश्यकता नास्ति, लोपे प्रत्ययलक्षणम् इत्येव सूत्रताम्। तर्हि प्रत्ययस्य इति पदस्य प्रत्ययस्य लुक् लुपः इत्यनेन सूत्रेण अनुवृत्तिं कृत्वा प्रत्ययस्य पदस्य लाभः भवति। अनुवर्तमानं प्रत्ययस्य लोपे इत्यनेन साकम् अन्वयः क्रियते तदा सूत्रस्य स्वरूपं भवति प्रत्ययलोपे प्रत्ययलक्षणम् इति। तर्हि उच्यते प्रथम प्रत्ययग्रहणस्य किं प्रयोजनं? तर्हि उच्यते अवयवलोपे प्रत्ययावयवलोपे मा भूत् प्रत्ययावयवलोपे प्रत्ययलक्षणं मा भूत् प्रथम प्रत्ययग्रहणं। कथमिति चेदुच्यते यदि प्रत्यय अवयवलोपेपि प्रत्ययलक्षणं भवति तर्हि आघनीय इति प्रयोगस्य सिद्धिः न भवति। तर्हि कथं तर्हि उच्यते आंग उपसर्गपूर्वक हन धातुः वर्तते। सूत्रं वर्तते आंगो यम हनः इत्यनेन सूत्रेण हन धातुः आत्मने पद भवति। तर्हि आत्मनेपद प्रत्यय विधिलिंग लकारे इट प्रत्यय आगच्छति, तर्हि आ हन इट इति भवति। तदनन्तरम् इटो अत् इत्यनेन सूत्रेण इट इत्यस्य स्थाने अत् भवति। लिंगः स्युट् इत्यनेन सूत्रेण स्युट् भवति, तर्हि आ हन सीय आ इति भवति। तदनन्तरं लिंगः सलोपोऽनन्त्यस्य इत्यनेन सूत्रेण सकारस्य लोपः भवति, तर्हि आ हन ईय इति भवति। तर्हि सूत्रं वर्तते गम हन जन घसां लोपः किंग तेनङ् इत्यनेन सूत्रेण हकार उत्तरवर्ती यकारस्य लोपः भवति। होहन्तेर् इडिन्नेषु इत्यनेन सूत्रेण घत्वं भवति, तर्हि आघनीय इति सिद्ध्यति। यदि प्रत्यय अवयवेपि प्रत्ययलोपेपि प्रत्ययलक्षणं भवति तर्हि आघनीय इति प्रयोगः न सिद्ध्यति। यदि आ हन ईय इत्यवस्थायां सकारस्य लोपः भवति, यदि तस्य प्रत्ययलक्षणं क्रियते तर्हि अनुसूत्रं वर्तते अनुदात्तोपदे समनति तनोत्यादीनाम् अनुनासिक लोपो झलि किङ्क्ति इत्यनेन सूत्रेण नकारस्य लोपः पत्ति वर्तते। अतः प्रत्यय
अतएव स्यूट् प्रत्ययः वर्तते। कथं स्यूट् इट् लिङ् लकार लिङ् इत्यस्य स्थाने इट् भवति, इट् प्रत्ययः वर्तते, तर्हि स्यूट् तस्य यदागमन्याय स्यूट् अपि प्रत्ययः भवति। अतः सकारस्य यदि प्रत्ययलक्षणं क्रियते तर्हि झलादि गित् प्रत्यय परे भविष्यति, अतः नकारस्य लोपः स्यात्, तर्हि आघ्नि इति प्रयोगः न सिद्ध्यति। अतः ज्ञायते अतः प्रथम प्रत्ययलक्षणं प्रत्ययलोपे प्रत्ययलक्षणं इत्यस्मिन् सूत्रे प्रथम प्रत्ययस्य ग्रहणं क्रियते। अतः प्रत्यय अवयलोपे मा भूत् प्रत्ययलक्षणं न भवति, अतः आघ्नि इति सिद्ध्यति। तदनन्तरम् अस्माभिः ज्ञायते प्रथम प्रत्यय परक यद् भाष्यं अस्माभिः ज्ञायते यदा प्रत्यय अवयवेपि प्रत्ययत्व व्यवहारः भवति, यदि प्रत्यय अवयवेपि प्रत्ययत्व व्यवहारः न स्वीक्रियते तर्हि एतद् यद् भाष्यं तस्य संगतिः न भवति। तर्हि यदि सकार प्रत्ययस्य अवयवः वर्तते, तत्र प्रत्ययस्य व्यवहारः क्रियते, तदेव प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सूत्रेण प्रत्ययलक्षणं भवति। यदि तत्र प्रत्ययस्य व्यवहारः न क्रियते तर्हि प्रत्ययलक्षणमेव न प्राप्तमेव न वर्तते। अतः ज्ञायते प्रत्ययलोपः एव नास्ति। अतः ज्ञायते प्रत्यय अवयवे प्रत्ययत्व व्यवहारः भवति। अतः विसर्जनीयस्य इति पदस्य अप्रत्ययस्य इति पदेन साकं समानाधिकरणेन अन्वयः क्रियते, तर्हि कविभिः कृतम् इत्यत्र सत्त्वापत्ति दोषः नास्ति। सिद्धान्तकौमुद्याम् अस्य सूत्रस्य उदाहरणं वर्तते आविष्कृतं दुष्प्रत्युहम् इति। तर्हि दुष्प्रत्युहं निष्कृतं, तर्हि निष्कृतम् इत्यत्र निः कृतम् इति वर्तते। तर्हि तत्र इकारोब्धक समुदायावयवः विसर्गः वर्तते, प्रत्ययरूपी विसर्ग भिन्नो विसर्गः वर्तते। अतः तत्र तस्य सत्त्वं भवति, तर्हि निष्कृतम् इति प्रयोगः सिद्धिः भवति। तत्र अप्रत्ययस्य इति किम्? अग्निः करोति, वायुः करोति इति उदाहरणं दीयते। तर्हि यदि सूत्रे अप्रत्ययस्य इति पदं न दीयते तदा सूत्रस्य अर्थः भवति कारोपधक समुदायावयवः यः विसर्गः तस्य सत्त्वं स्यात् कुपोः परयोः। तत् अग्निः करोति इत्यत्र इकारोपधक विसर्गः वर्तते, तत्र सत्त्वं प्राप्तं वर्तते। का वर्गे करोति इत्यत्र का परे वर्तते, अतः तत्र सत्त्वापत्ति दोषः। अतएव अप्रत्यय इति पदं तत्र दीयते। अतः सूत्रस्य अर्थः भवति इकारोपधक समुदायावयवः यः विसर्गः प्रत्ययरूपी विसर्ग भिन्नो यः विसर्गः तस्य सत्त्वं स्यात् कुपो परयोः। अतः तत्र सत्त्वं न भवति, नास्ति दोषः इत्युक्तोऽहं विरमामि। रामाय रामभद्राय रामचंद्राय विदिशे रघुनाथाय नाथाय सीताय पतये नमः। भूवादयो धातवः इति सूत्रम् अधिकृत्य किञ्चित् अहं वक्तुं कामये। द्विपदात्मकम् इदं सूत्रम्। भूवादयः समस्त प्रथमान्तं पदं, धातवः इति प्रथमान्तं पदम्। भूवादयः इत्यत्र समासः वर्तते। भूश्च वाश्च इति भुवौ, आदिश्च आदिश्च इति आदि, भू आदि येषान्ते भूवादयः द्वन्द्वगर्भ बहुव्रीहि समासः वर्तते। अस्य सूत्र द्वन्द्वगर्भी बहुव्रीहि समासः वर्तते। अतः प्रथम आदि इत्यस्य प्रभृत्यर्थक आदि इति अन्वयः भवति, द्वितीय आदि इत्यस्य प्रकारार्थक आदि इत्यस्य अन्वयः भवति। किम अतः सूत्रर्थः भवति भूप्रभृतयाः वा सदृशाः भूप्रभृतयाः वा सदृशाः धातवः शब्दाः धातुसंज्ञकाः स्युः। किन्तु अत्र जिज्ञासा भवति
यत्र साव्यक्षा भवति तत्रैव द्वन्द्वसमासः भवति। किं नाम साव्यक्षः तत् का नाम साव्यक्षः तत् एक धर्मावच्छिन्नस्य एक धर्मावच्छिन्न संसर्गेण एक धर्मावच्छिन्ने अन्वयः साव्यक्षः भवति। यतोहि भू इति समुदायस्य एक धर्माव भू अतः भू प्रभृत्यार्थक भू आदित्यस्य प्रथम प्रभृत्यार्थक आदित्यस्य अन्वय प्रथम आदित्य प्रभृत्यार्थक आदित्य अन्वय भवति एवंच द्वितीय आदित्य प्रकारार्थक इत्यस्य अन्वय भवति। अतः भू इत्यस्य अन्वय समुदायस्य अन्वय भवति। वशिष्ठ सवशिष्ट अतः एक धर्म अतः सव्यक्षा नास्ति अतः समासः न भवति। किन्तु भू इति समुदायस्य स्वविशिष्ट श्री गुरुभ्यो नमः। लिंगम त्रिमिदम इत्यस्योपरि अहं किंचित वच्मि। स्वार्थानुमिति परार्थानुमिति लिंग परामर्श एव कारणम लिंग परामर्श एव कारणम तज्ज किम नाम लिंगत्वं लिंगस्य लक्षणं किम काच व्युत्पत्ति लीनम अर्थम गमयति इति लिंगम अस्य लक्षणम् अस्ति यत् लिंगम त्रिविधम अन्वय व्यतिरेकी केवलान्वयी केवल व्यतिरेकी। प्रथमं तावत् अन्वय व्यतिरेकी अस्य लक्षणम् अस्ति यत् अन्वय व्याप्ति मत्वम् अन्वय नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रियमानिलेभ्यो नमोस्तु चंद्रार्कमरुद्गणेभ्यः सर्वेभ्यो नमो नमः। लः कर्मणि च भावे च कर्मकेभ्यः अस्य सूत्रस्य विषये विचारः क्रियते। अस्मिन् सूत्रे षट्पदानि सन्ति। लः प्रथमान्तं पदं, कर्मणि सप्तम्यन्तं पदं च अव्ययपदं, भावे सप्तम्यन्तं पदं च अव्ययपदम्, अकर्मकेभ्यः इति पंचम्यन्तं पदम्। अस्मिन् सूत्रे वाक्यद्वयं वर्ततः। प्रथमं वाक्यं लः कर्मणि च, द्वितीयं वाक्यं भावे च अकर्मकेभ्यः। अग्रे प्रथमं वाक्यं लः कर्मणि च, द्वितीयं वाक्यं भावे च अकर्मकेभ्यः। प्रथमं वाक्यं चकारात् कर्तरिकृत इत्यनेन सूत्रेण कर्तरि अनुवर्तते एवंच धातोः सूत्रस्य अधिकारः आगच्छति। तर्हि प्रथमं वाक्यस्य अर्थः वर्तते सकर्मकेभ्यः धातुभ्यः लकाराः कर्मणि कर्तरि अर्थे भवन्ति। द्वितीयं वाक्यं चकारात् कर्तरिकृत इत्यनेन सूत्रेण कर्तरि अनुवर्तते एवंच धातोः सूत्रस्य अधिकारः आगच्छति। तर्हि द्वितीयस्य वाक्यस्य अर्थः वर्तते अकर्मकेभ्यः धातुभ्यः लकाराः कर्मणि कर्तरि भावे अर्थे भवन्ति। इत्यत्र सकर्मक धातोः कः, सकर्मस्य धातोः लक्षणं किम्, अकर्मक धातोः कः, कर्मक धातोः लक्षणं किम् इति जिज्ञासा भवति। तर्हि मया उच्यते सकर्मस्य धातोः लक्षणं वर्तते फलव्यधिकरण व्यापारवाचकत्वं सकर्मकत्वम्। अकर्मस्य धातोः लक्षणं वर्तते अकर्मकस्य धातोः लक्षणं वर्तते फल समानाधिकरण व्यापारवाचकत्वम् अकर्मकत्वम्। सकर्मक धातुः वर्तते पच। अस्य धातोः अर्थः वर्तते विक्लित्यानुकूल व्यापारः। विक्लिति इति फलं वर्तते। व्यापारः भूतकारत्व अधः संतापनत्व इत्यादि व्यापारः वर्तते। विक्लिति इति फलम् ओदने वर्तते। विक्लिति इति फलं वर्तते। भूतकारत्व अधः संतापनत्व इत्यादि व्यापारः वर्तते। विक्लिति इति फलम् ओदने वर्तते। भूतकारत्व अधः संतापनत्व इत्यादि व्यापारः भंडारी महोदय वर्तते। अतः फलव्यधिकरण व्यापारः
भूतकारात् अधसन्तापनात् वर्तते तद्वाचकः धातु पच धातु वर्तते अतः पच धातु सकर्मक धातु वर्तते अकर्मक धातु वर्तते सिंह स्वप्ने अस्य धातोः अर्थः वर्तते शयनानुकूल व्यापारः शयन इति फलं वर्तते प्रकोष्ठे गमनं नेत्रपिधानम् इत्यादि व्यापारः वर्तते एकः बालकः वर्तते देवदत्तः प्रकोष्ठे गमनं नेत्रपिधानम् इत्यादि व्यापारः वर्तते सर्वे सर्वे छात्रा सचिन भैया शयन इति फलं वर्तते प्रकोष्ठे गमनं नेत्रपिधानम् इत्यादि व्यापारः वर्तते एकः बालकः वर्तते देवदत्तः शयनम् इति फलं देवदत्ते वर्तते प्रकोष्ठे गमनं नेत्रपिधानम् इत्यादि व्यापारः अपि देवदत्ते वर्तते अतः फल समानाधिकरण व्यापारः प्रकोष्ठे गमनं नेत्रपिधानं वर्तते तद्वाचकः धातुः सिंह स्वप्ने वर्तते अतः सिंह स्वप्ने धातु कर्मक धातु वर्तते फल स्वाधिकरण वृत्तित्वम् फल अधिकरण वृत्तित्वम् जी फल शयनं वर्तते एकः बालकः वर्तते देवदत्तः शयनम् इति फलं देवदत्ते वर्तते एकः बालकः जी जी शयनम् इति फलं देवदत्ते वर्तते प्रकोष्ठे गमनं नेत्रपिधानम् इत्यादि व्यापारः अपि देवदत्ते वर्तते अतः फल समानाधिकरण व्यापारः प्रकोष्ठे गमनं नेत्रपिधानम् तद्वाचकः धातु सिंह स्वप्ने धातु वर्तते अतः सिंह स्वप्ने धातु अकर्मक धातु वर्तते तर्हि अतएव सकर्मकेभ्यः धातुभ्यः लकाराः कर्मणि कर्तरि अर्थे भवन्ति एवञ्च अकर्मकेभ्यः धातुभ्यः लकाराः भावे कर्तरि अर्थे भवन्ति एतावदेव अहं कर्तरि कृते तेन सूत्रेण आगच्छति कौडिन्य वंशतिलको गुरुरंग भरतः गोविंद देशिक पदे निहितात्मभाराम श्रीमान जनार्दन गुरु शरणं सदा नाम अत विराजमानः गुरुवरेभ्यः भ्रातवरेभ्यः अहं प्रणमामि शुद्ध्योपासति विषये किंचित वक्तुम् इच्छामि एको इति सूत्रेण अस्मिन् सूत्रे त्रीणि पदानि सन्ति एकः इति सूत्रे त्रीणि पदानि सन्ति एकः षष्ठं पदमस्ति यणः प्रथमान्त पदमस्ति अचि सप्तम्यन्त पदमस्ति प्रथमान्त पद प्रयोज विषयतः श्रुत्वम् आदिसत्वं षष्ठ्यन्त पद प्रयोज विषयतः श्रुत्वं स्थानित्वं पंचम्यन्त सप्तम्यन्त इत्येतदन्तर पद प्रयोज विषयतः श्रुत्वं निमित्तत्वम् एकः षष्ठं पदमस्ति अत्र षष्ठी स्थानयोगः इति सूत्रेण स्थाने पद उपतिष्ठति अनिर्धारित विशेष या षष्ठी तदन्तं यत् पदं तदपद घटते शास्त्रे स्थाने इति पद उपतिष्ठते एकः स्थाने यणादिशः स्यात् अचि परे समितायां विषये शुद्ध्योपास्यति स्थिते अत्र सकार उत्तरवर्ती अकार उकार धकार उत्तरवर्ती इकार यणादेशः प्राप्ते यणादेशः वर्तते अत्र धकार व्यवधान अस्ति धकार उत्तरवर्ती इकार उपा सर्वेभ्यो नमो नमः। शुद्ध्योपास्यः अहं शुद्ध्योपास्यः विषये वदामि। इको यणचि अस्मिन् सूत्रे त्रीणि पदानि सन्ति। इकः इति षष्ठन्तं पदं वर्तते, यण इति प्रथमान्तं पदं वर्तते, अचि इति सप्तम्यन्तं पदं वर्तते। इकः इति षष्ठन्तं पदं वर्तते, अतः षष्ठी स्थाने योगा अनेन सूत्रेण स्थाने इति पदम् आगच्छति। अचि इति परसप्तमी वर्तते, अतः अचि परे इत्यर्थस्य लाभो भवति। अतः इक इति अनन्तरं षष्ठी स्थाने योगा अनेन सूत्रेण स्थाने इति पदम् आगच्छति
स्यात् क्रियायाः अध्याहारो भवति तर्हि इको यणचि अस्य सूत्रस्य अर्थः भवति इकः स्थाने यण् स्यात् अचि परे सहिता विषये सुधि उपास इति उदाहरणं वर्तते इक इति प्रत्याहारः वर्तते इकारादि कांत समुदाय घटक वर्णानां बोधो भवति अतः इकारादि कांत समुदाय घटकः दीर्घकारः नास्ति एक प्रत्याहारे चत्वारः वर्णाः तत्र आगच्छन्ति कः इ उ रिल् रि इत्यत्र दीर्घकारः नास्ति सुधि इत्यत्र दीर्घकारः अस्ति तर्हि कथं तस्य स्थाने यण् भवति इति प्रश्नः आगच्छति तर्हि उत्तरं देयम् अणुदित् सवर्णस्य प्रत्ययः इदं सूत्रं प्रवर्तते अणग्रहणेऽपि प्रवर्तते अर्थव्यापि प्रत्याहार ग्रहणेऽपि प्रवर्तते अतः एक अर्थव्यापि प्रत्याहारः वर्तते तर्हि इक प्रत्याहारेण सवर्णीनां बोधो भवति ह्रस्वापि वर्तते प्लुतापि ह्रस्वापि वर्तते दीर्घापि वर्तते प्लुतापि वर्तते अतः दीर्घकारः इति एक प्रत्याहारे आगच्छति तर्हि सुधि इत्यत्र दीर्घकारः अस्ति स एक अस्ति तस्य स्थाने यण् भवति अचि परे उपास्य घटक उकारः वर्तते सकार उत्तरवर्ती उकारः स्थाने यण् प्राप्तः भवति अचि परे धकार उत्तरवर्ती इकारः वर्तते उपास्य उकारः स्थाने यण् प्राप्तः भवति अचि परे पकार उत्तरवर्ती अकारः वर्तते व्यवहित अतः व्यवहितस्य स्थाने यण् प्राप्तः भवति अव्यवहितस्य स्थाने यण् प्राप्तः भवति व्यवहित कुत्र अस्ति अव्यवहित कुत्र अस्ति तर्हि सकार उत्तरवर्ती उकारस्य स्थाने यण् प्राप्तः भवति स व्यवहित अस्ति धकारस्य व्यवधानम् अस्ति स व्यवहित अस्ति उपास्य उकारः स्थाने यण् प्राप्तः भवति स व्यवहित अस्ति पकारस्य व्यवधानम् अस्ति स व्यवहित अस्ति अतः धकार उत्तरवर्ती इकारस्य स्थाने यण् प्राप्तः भवति स व्यवहित अस्ति इत्यत्र कोऽपि व्यवधानं नास्ति स अव्यवहित अस्ति तर्हि व्यवहितस्य स्थाने यण् प्राप्तः भवति अव्यवहितस्य स्थाने यण् प्राप्तः भवति इति अनियमः भवति तर्हि अनियमे नियमकारी परिभाषा सूत्रं प्रवर्तते तस्मिन् निर्दिष्टे पूर्वस्य अस्य सूत्रस्य अर्थः वर्तते औपश्लेषिकाधिकरण सप्तम्यन्त पद घटिते शास्त्रे अव्यवहिते पूर्वस्य इति पदद्वयम् उपतिष्ठते औपश्लेषिकाधिकरण सप्तम्यन्त पद इको यणचि इत्यत्र अचि औपश्लेषिकाधिकरण सप्तम्यन्त पद घटिते शास्त्रे इको यणचि अतः अव्यवहिते पूर्वस्य इति पदद्वयम् इको यणचि अस्य सूत्रस्य आगच्छति तर्हि इको यणचि अस्य सूत्रस्य अर्थः भवति पूर्वस्य इकः स्थाने यण् स्यात् अव्यवहिते अचि परे संहिता विषये पूर्वस्य एक सकार उकारः वर्तते तस्य स्थाने यण् प्राप्तः न भवति अव्यवहित अचि परे नास्ति उपास पूर्वस्य एक उपास्य उकारः वर्तते तस्य स्थाने यण् प्राप्तः न भवति अव्यवहित अचि परे नास्ति किन्तु धकार उत्तरवर्ती इकारः स्थाने यण् प्राप्तः भवति अव्यवहित अचि परे उपास उकारः वर्तते तर्हि धकार सुधि इत्यत्र धकार उत्तरवर्ती इकारः स्थाने यण् प्राप्तः भवति तर्हि अनियमः वर्तते एकस्य स्थाने अन्यकेषां प्राप्तिः वर्तते तर्हि अग्रे सूत्रं प्रवर्तते स्थाने अन्तरतमः अस्य अर्थः वर्तते सदृशतमः आदेशः स्यात् तर्हि इकारः स्थाने य आदेशः भवति इकारः स्थानतालु वर्तते यकारः स्थानतालु वर्तते तर्हि इकारः स्थाने य आदेशः भवति तर्हि स्थितिः वर्तते सुधायधन उपास्यः अग्रे सूत्रं प्रवर्तते अनच् च अस्य सूत्रस्य अर्थः वर्तते अचः परस्य यरः स्थाने द्वित्वं स्यात् न तु अचि परे विकल्पेन अचः सकार उकारः वर्तते अचः परस्य यर् धकारः वर्तते सुधया इत्यत्र धकारः वर्तते तस्य स्थाने द्वित्वं भवति न तु अचि परे यकार परे अस्ति तर्हि धकारस्य स्थाने द्वित्वं भवति तर्हि स्थितिः भवति सुधाधयधन उपास्यः अग्रे सूत्रं प्रवर्तते झलां जषसि अस्य सूत्रस्य अर्थः वर्तते पूर्वस्य झलां स्थाने जस् आदेशः स्यात् अव्यवहिते झसि परे पूर्वस्य झलां सुधाधय इत्यत्र पूर्वधकारः अस्ति तस्य स्थाने जस् आदेशः भवति दकारः अव्यवहिते झसि परे परधकारः अस्ति सुधाधय इत्यत्र परधकारः अस्ति तर्हि पूर्वधकारः स्थाने दकार आदेशः दकार आदेशः भवति तर्हि स्थितिः वर्तते सुधाधयधन उपास्यः अग्रे सूत्रं प्रवर्तते संयोगान्तस्य लोपः अस्य सूत्रस्य अर्थः वर्तते संयोगान्तस्य पदस्य लोपः स्यात् संयोगान्त पद सुधाधय तस्य लोपः प्राप्तः भवति अग्रे सूत्रं प्रवर्तते अलु अन्तस्य अस्य सूत्रस्य अर्थः वर्तते अल् समुदाय बोधक पदोत्तर स्थान षष्ठी घटिते शास्त्रे अन्त्यस्य अलः इति पदद्वयम् उपतिष्ठते अल् समुदाय बोधक पद संयोगांत पद अल् समुदाय बोधक पदोत्तर षष्ठी संयोगान्तस्य इत्यत्र षष्ठी तद घटित शास्त्र संयोगान्तस्य लोपः अतः अन्त्यस्य अलः इति पदद्वयम् संयोगान्तस्य लोपः
अनेन सूत्रेण अस्मिन् सूत्रे आगच्छति तर्हि संयोगान्तस्य लोपः अस्य सूत्रस्य अर्थः भवति संयोगान्तस्य पदस्य अन्त्यस्य अलः स्थाने लोपः स्यात् तर्हि संयोगान्तस्य पदस्य सूदाधाय अन्त्यस्य अलः यकारः वर्तते तस्य लोपः प्राप्तः भवति अग्रे वार्तिकं प्रवर्तते यणः प्रतिषेधो वाच्यः अस्य अर्थः वर्तते यणः लोपः निषेधः स्यात् तर्हि सूदाधाय इत्यत्र यकारः स यण् अस्ति तस्य लोपः प्राप्तः भवति स निषेधः भवति तर्हि स्थितिः वर्तते सूदाधाय धनुपास्य वर्णसम्मेलने कृते शुद्ध्युपास्य इति सिद्धं वर्तते अतः अनचिच अनेन सूत्रेण विकल्पेन दुत्तं भवति तर्हि विकल्पेन दुत्तं न भवति तर्हि एककारस्य घटित रूपं प्रवर्तते शुद्ध्युपास्यः इत्युक्त्वा विरमामि सर्वेभ्यः नमः सभाभ्यः सभापतिभ्यश्च नलुम्ताङ्गस्य इति निषेधो अनित्यः इति विषयमाधारीकृत्य किञ्चित् वदामि उधर देखिए छोटू ध्यान देना इकोच विभक्तौ अस्मिन् सूत्रे अचिग्रहणात् ज्ञापयति न लुम्ताङ्गस्य इति निषेधो अनित्यः कथं यतोहि यदि इकोच विभक्तौ अस्मिन् सूत्रे अचिग्रहणं न क्रियते तर्हि का समस्या तर्हि उच्यते यदि अचिग्रहणं न क्रियते तर्हि हलादौ विभक्तौ अपि नुं भविष्यति कथं यथा वारिभ्याम् इत्यत्र वारि शब्दात् भ्यां विभक्ति आगच्छति अत्र हलादि विभक्ति वर्तते अतः अत्रापि नुं भविष्यति अतः वारिन् भ्याम् इति भवति अत्र तु न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति तर्हि वारिभ्याम् इति सिद्ध्यति तर्हि अत्र समस्या नास्ति किन्तु सम्बुद्धौ हे वारि इत्यत्र समस्या अस्ति कथं यतोहि हे वारि सुवर्तते अत्र नुं भविष्यति अतः हे वारिन् सु इति भवति अत्र किं भवति समोर् नपुंसकात् इत्यनेन सु इत्यस्य लुग् भवति तर्हि सु इत्यस्य लुग् भवति तर्हि किं न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति तर्हि अत्र हे वारि इति सिद्ध्यति तर्हि अत्र अचिग्रहणं किमर्थम् उच्यते यदि अत्र अचिग्रहणं न क्रियते तर्हि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सु इत्यस्य प्रत्ययलक्षणं भवति तर्हि नगि सम्बुद्धयोः इत्यनेन किं भवति नकारलोपस्य निषेधः भवति तर्हि हेवारि इति इत्येव भवति तर्हि हेवारि इति न सिद्ध्यति अतः अत्र अचिग्रहणं कर्तव्यं तर्हि अत्र अजादिव्यक्ति नास्ति अतः अत्र नुं न भवति नास्ति अत्र किं भवति प्रत्ययलक्षणस्य न लुम्ताङ्गस्य इत्यनेन निषेधः भवति प्रत्ययलक्षणस्य न लुम्ताङ्गस्य इत्यनेन निषेधः भवति तर्हि निषेधः भवति तर्हि न लोपः प्रातिपदिक तर्हि न सम्बुद्धौ इत्यनेन नकारलोपस्य निषेधः न भवति अतः न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारलोपः भवति तर्हि हेवारि इति सिद्ध्यति अतः अचिग्रहणमत्र व्यर्थं वर्तते अतः व्यर्थं सज्ञापयति न लुम्ताङ्गस्य इति निषेधो अनित्यः अतः यदा न लुम्ताङ्गस्य इति निषेधः प्रवर्तते तदा न लोपः प्रातिपदिक यदा लुम्ताङ्गस्य निषेधः प्रवर्तते तदा न प्रवर्तते न भवति तदा सम्बुद्धि परे न मिलिष्यति तदा न सम्बुद्धौ इत्यनेन नकारलोपस्य निषेधः न भवति अतः न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारलोपः भवति तर्हि हेवारि इति सिद्ध्यति किन्तु यदा न लुम्ताङ्गस्य इति निषेधः न प्रवर्तते तदा किं भवति ह्रस्वस्य गुणः यदा प्रवर्तते तदा न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारलोपः भवति तर्हि हेवारि इति सिद्ध्यति यदा न प्रवर्तते तदा ह्रस्वस्य गुणः ह्रस्वस्य गुणः इत्यनेन गुणः भवति तर्हि हेवारि इति सिद्ध्यति अतः नास्ति दोषः आपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्
अस्यां सभायाम् उपस्थितान् गुरुचरणान् तान् गुरुचरणान् प्रणम्य वैयाकरण सिद्धांत कौमुद्याः अनुसारेण उकालो झलस्व दीर्घप्लुतः इति सूत्रमाधारीकृत्य किञ्चित् विचारः प्रस्तौमि। षड्विधेषु सूत्रेषु इदं सूत्रं संज्ञासूत्रम्। अस्मिन् सूत्रे त्रीणि पदानि सन्ति। उकालः इति समस्तप्रथमान्तम्, अचः इत्यपि प्रथमान्तम्, हर्षदीर्घप्लुतः इति समस्तप्रथमान्तम्। सर्वादौ उकालः इत्यत्र कः समासः? तर्हि प्रथमम् उ इत्यत्र द्वन्द्वसमासः। ऊष्य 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 इति वः। अत्र उ उ उ इति त्रयाणाम् एकमात्र द्विमात्र त्रिमात्राणां सवर्णदीर्घे सति उ इति भवति। एवञ्च उ शब्दस्य प्रथम उ शब्दस्य जसि परतो यणि च कृते सति वः इति सिद्ध्यति। तर्हि वः इत्यस्य काल इत्यनेन सह बहुव्रीहि समासः। तर्हि वामकालो यस्य इति कालः। किन्तु अत्र यतो हि बहुव्रीहि समासः तत्रैव भवति यत्र सामानाधिकरणम् अस्ति। किन्तु अत्र उ इति वर्णपर्यायः एवञ्च कालसिद्धः जन्यानां जनकः जगतामाश्रयः कालः। तर्हि उभयोः सामानाधिकरणं नास्ति। तर्हि अत्र उकालः इत्यत्र कथं बहुव्रीहि समासः? तर्हि अत्र उ इत्यत्र सोच्चारणाधिकरणकाल उ इत्यस्य सोच्चारणाधिकरणकालसदृशे लक्षणा क्रियते। तर्हि उकारः इत्यस्य अर्थो भवति उकारोच्चारणाधिकरणकालसदृशः, उकारोच्चारणाधिकरणकालः। तर्हि उकालो झलसुदीर्घप्लुतः। अस्य सूत्रस्य अर्थो भवति एकमात्रक द्विमात्रक त्रिमात्रक उकारोच्चारणाधिकरण कालसदृशः कालः यस्य च सा क्रमेण हर्षदीर्घप्लुतसंज्ञकः स्यात्। तर्हि यथा राम इत्यत्र एकमात्रक अकारः तस्य हर्षसंज्ञः स्यात्। किन्तु एवञ्च पुनः अत्र जिज्ञासा भवति हस्वदीर्घप्लुतः इत्यत्र कः समासः? तर्हि यदि अत्र हस्वदीर्घप्लुतः इत्यत्र यदि समाहारद्वन्द्वसमासः क्रियते चेत् तर्हि ह्रस्वस्य दीर्घस्य प्लुतस्य इति एतेषां समाहारः हस्वदीर्घप्लुतम् इति भवति। यतो हि समाहारद्वन्द्वसमासे समुदाय इति प्रधानीभूतः अस्ति एवञ्च अवयव इति अप्रधानीभूतः। एवञ्च समाहारद्वन्द्वसमासे सानुपुंसकम् इत्यनेन सूत्रेण नपुंसकलिङ्गम् अपि भवति। अतः यदि अत्र हर्षदीर्घप्लुतः इत्यत्र यदि समाहारद्वन्द्वसमासः क्रियते चेत् तर्हि ह्रस्वस्य दीर्घस्य प्लुतस्य इति एतेषां समाहारः हर्षदीर्घप्लुतम् इति भवति। एवञ्च यदि अत्र इतरेतरयोगद्वन्द्वसमासः क्रियते चेत् तर्हि ह्रस्वस्य दीर्घस्य प्लुतस्य इति हर्षदीर्घप्लुतः भवति। यतो हि इतरेतरयोगद्वन्द्वसमासे समुदाय इति अप्रधानीभूतः एवञ्च अवयव इति प्रधानीभूतः। अतः किन्तु अत्र तु न हर्षदीर्घप्लुतः अस्ति न तु हर्षदीर्घप्लुतम् अस्ति। तर्हि अत्र कः समासः? यदि अत्र समाहारद्वन्द्वसमासः क्रियते चेत् तर्हि सानुपुंसकम् इति लिङ्गविधायकशास्त्रस्य बाधं कृत्वा सौतत्वात् पुंस्तं च कृते सति हर्षदीर्घप्लुतः इति सिद्ध्यति। एवञ्च यदि इतरेतरयोगद्वन्द्वसमासः क्रियते चेत् तर्हि बहुषु बहुवचनम् इति शास्त्रस्य बाधं कृत्वा हर्षदीर्घप्लुतः इति सिद्ध्यति। तर्हि अत्र उच्यते लिङ्गमशिष्यं लोकाश्रयत्वात् लिङ्गस्य। यतो हि लिङ्गविधायकं शास्त्रं कर्तव्यं लिङ्गस्य लोकाश्रयत्वात्। लिङ्गविधायकशास्त्रस्य बाधं कर्तव्यं लिङ्गस्य लोके सिद्धत्वात्। लिङ्गविधायकं शास्त्रं न कर्तव्यं लिङ्गस्य लोके सिद्धत्वात्, तर्हि लोकाश्रयत्वात्। तर्हि अत्र स्थानपुंस्कम् इति लिङ्गविधायकं शास्त्रमस्ति। एवञ्च बहुवचनम् इति बहुवचनम् इति बहुवचनं करोतु बहुत संख्या जी बहुवचनम् इदं सूत्रं बहुत व्याख्यायां बहुवचनं करोति। तर्हि अत्र लिङ्गविधायकं शास्त्रं सानुपुंस्कम्, अतः तस्यैव बाधं कृत्वा सौतत्वात् पुंस्तं च कृते सति ह्रस्वदीर्घप्लुतः इति सिद्ध्यति इत्येव उक्त्वा अहं सर्वेभ्यो नमः। विषय पढ़ गया गौता विषय सर्वेभ्यो नमो नमः। अमरकोशस्य अर्थसहित व्याख्यां कुर्मः। अष्टादश बुद्धस्य 18 नामानि सन्ति।
सर्वज्ञः सुगतो बुद्धो धर्मराजस्तथागतः समन्तभद्रो भगवान् मारजिल्लोकजिज्जिनः षड्भिज्ञो दशबलो द्वयवादी विनायकः मुनीन्द्रः श्रीगणः शास्ता मुनिः शाक्यमुनिस्तुयः सर्वज्ञः सुगतः बुद्धः धर्मराजः तथागतः समन्तभद्रः भगवान् मार्जिल्लः कजिज्जिनः मार्जित लोकः मार्जित लोक जिज्जिनः षड्विज्ञ दस बलः द्वयवादी अद्वयवादी विनायकः मुनीन्द्रः श्रीघनः शास्ता मुनिः सर्वे पुल्लिंगाः सन्ति। शाक्य मुनेः सप्तनामानि सन्ति। सशाक्य सिंह सर्वार्थ सिद्ध सौतोदनिश्चसः गौतमश्चार्क बंधुश्च माया देवी सुतश्च सः शाक्य सिंह सर्वार्थ सिद्ध गौतम आर्क बंधु माया देवी सुतः सर्वे पुल्लिंगाः सन्ति। अग्रे ब्रह्म नमः अमर कोशस्य अर्थ सहित व्याख्यां कुर्मः। स्वर्गलोकस्य नवनामानि सन्ति। स्वरभ्यां स्वर्गनाक त्रिदिवत्रिदशालया सुरलोको द्यौ दिवौ द्वे स्त्रियां क्लीवे त्रिविष्टपम्। स्वरः स्वर्गः नाकः त्रिदिवः त्रिदशालयः सुरलोकः द्यौ दिव त्रिविष्टप। स्वरः इति अव्ययं वर्तते। स्वर्गः नाकः त्रिदिवः त्रिदशालयः सुरलोकः एते पुल्लिंगाः सन्ति। द्यौ दिव शब्दः स्त्रीलिंगः वर्तते। त्रिविष्टप शब्दः नपुंसकलिंगः वर्तते। देवतानाम् अष्टादश नामानि सन्ति। अमरा निर्जरा देवास्त्रिदशा विबुधासुराः सुपर्वाणः सुमनसस्त्रिदिवेशादिवौकसः आदितेयादिविशदो लेखादितिनन्दना आदित्यार्यभुवो स्वप्ना अमर्त्या अमृतान्दसा बर्हिर्मुखः क्रतुभुजो गीर्वाणा दानवारया वृन्दारका दैवतानि पुंसिवा देवता स्त्रियाम्। अमरा निर्जरा देवास्त्रिदशाः विबुधाः सुराः सुपर्वाणः सुमनसः त्रिदिवेशाः दिवौकसः आदितेयाः दिविशदः लेखा आदित्यनन्दनाः आदित्यः ऋभवः स्वप्नः अमर्त्याः अमृतान्दसः बर्हिर्मुखाः क्रतुभुजः गीर्वाणाः दानवारयः वृन्दारकाः दैवत देवताः। दैवत शब्दः पुल्लिंग नपुंसक लिंगाश्च वर्तते। देवता शब्दः स्त्रीलिंगः वर्तते। अन्य सर्वे पुल्लिंगाः सन्ति। आदित्यादीनां नवनामानि सन्ति। सर्वेभ्यो नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अद्य मितचोन्त्यात्परः इति सूत्रम् अवलम्ब्य किञ्चित् वक्तुं कामये। इत्यस्मिन् सूत्रे चत्वारि पदानि सन्ति। मिद इति प्रथमान्तं पदम्, अच इति षष्ठ्यन्तं पदम्, अन्त्यात् इति पञ्चमन्तं पदम्, पर इति प्रथमान्तं पदम्। अच इत्यत्र यतस्य निर्धारणम् इति सूत्रेण निर्धारणषष्ठीविभक्ति भवति। इत्यत्र निर्णाम इत्यत्र निर्धारणषष्ठीविभक्ति वर्तते। अतः यस्मात् निर्धार्यते नरारब्ध समुदायात् निर्धार्यते, यस्य निर्धार्यते द्विजस्य निर्धार्यते, येन निर्धार्यते श्रेष्ठत्व धर्मेण निर्धार्यते। यत्र यस्मात् निर्धार्यते तादृश समुदाय वाचकात् एव षष्ठीविभक्ति आगच्छति। तथैव अत्रापि अच इत्यर्थ निर्धारणे षष्ठीविभक्ति भवति। तत्रापि यस्मात् निर्धार्यते अजारब्ध समुदायात् निर्धार्यते, यस्य निर्धार्यते अन्त्यत्व विशिष्ट अचः निर्धार्यते, येन निर्धार्यते अन्त्यत्व धर्मेण निर्धार्यते। अत्र भवति जिज्ञासा समुदायस्य निर्धार्यमाने अन्वयः उत वा पृथक्कृति प्रयोजक धर्मे अन्वयः इति भवति पक्षद्वयम्। प्रथमं समुदायस्य पृथक्कृति प्रयोग धर्म एव अन्वयः क्रियते। केन सम्बन्धेन? स्वघटकवृत्तित्व स्वघटक निर्धार्यमानेतर यावत् अवृत्तित्व एतत् उभय सम्बन्धेन समुदायस्य पृथक्कृति प्रयोग धर्मे अन्वयः क्रियते। यथा स्व अजारब्ध समुदायः तद्घटक अन्त्यत्व विशिष्ट अचः तद्वृत्ति अन्त्यत्व तद्वृत्तित्वम् अन्त्यत्वे
इति प्रथम संबंधगतः अंत्यत्वे पृथक्कृति प्रयोगधर्मे अंत्यत्वे। द्वितीयः स्व अजारब्ध समुदायः तद घटक निर्धार्यवान अंत्यत्व विशिष्ट अचः तदेतर यावत् अच तद घटक निर्धार्यमान अच तदेतर यावत् अनंत्य अच तद आवृत्तित्व अंत्यत्व तदावृत्तित्व अंत्यत्वे इति संबंधेन समुदायस्य पृथक्कृति प्रयोग धर्मे अन्वयः भवति। द्वितीय समुदायस्य निर्धार्यमाने अन्वयः क्रियते तर्हि केन संबंधेन क्रियते इति उच्यते स्वविशिष्ट श्रेष्ठवत्व संबंधेन क्रियते। स्व आजारब्ध समुदायः वैशिष्ट्यञ्च स्वघटकवृत्तित्व स्वघटक निर्धार्यमानेतर यावत् आवृत्तित्व संबंधेन स्वविशिष्ट अंत्यवत्व संबंधेन अंत्यत्वत्व संबंध श्रेष्ठवत्व संबंध तर्हि समुदायस्य निर्धार्यमाने केन संबंधेन स्वविशिष्ट अंत्यवत्व संबंधेन भवति। तर्हि स्व अजारब्ध समुदाय वैशिष्ट्यंच तर्हि स्वघटक वृत्तित्व स्वघटक निर्धार्यमानेतर यावत् अवृत्तित्व संबंधेन अंत्यत्ववत् अचः अंत्यत्वत्व अचः वर्तते। तर्हि अत्र एतयोः द्वयोः पक्षयोः मध्ये कतर पक्षः समीचीनम् इति भवति जिज्ञासा। तर्हि एकं सूत्रं वर्तते अचोन्त्यादिति। अत्र अन्त्यपदस्य अच्यान्वयः वर्तते। तर्हि अन्त्यपदस्य अचि अन्वयः वर्तते न तु आदिपदार्थे। अन्त्य आदि एतयोः द्वयोः मध्ये समासः कर्तुं शक्यते चेत् अत्र समासः नैव भवितुं शक्यते। कथं? सामर्थ्याभावात्। तर्हि अत एव भाष्यकारेण उक्तं गमकत्वात् समासः। यदि अत्र समुदायस्य निर्धार्यमाने अन्वयः भवति चेत् अन्त्य आदिपदार्थद्वयोः मध्ये सामर्थ्यमस्ति तर्हि समासः भवितुं शक्यते। गमकत्व समास इत्यस्य आवश्यकता एव नास्ति। नास्ति अचिपदार्थे अनुवर्तते सविशेषणत्वात्। अन्त्यपदस्य अचिपदार्थे अनुवर्तते अन्त्यपद सविशेषणं वर्तते। सविशेषणं वर्तते सविशेषणात् सामर्थ्यं नास्ति। सामर्थ्यस्य अन्त्यपदस्य आदिपदार्थेन सह समासः नैव भवितुं शक्यते सामर्थ्याभावात्। अत एव भाष्यकारेण उक्तं गमकत्वात् समासः। यदि समुदायस्य निर्धार्यमाने अन्वयः भवति चेत् अत्र अन्त्यादि द्वयोः पदार्थमध्ये समासः भवितुं शक्यते तर्हि गमकत्वात् समासः इत्यस्य आवश्यकता एव नास्ति। अतएव ज्ञायते समुदायस्य पृथक्कृति प्रयोग धर्म एव अन्वयः कर्तव्यः न तु निर्धार्यमाने। निर्धार्यमाने अत्र अचोन्त्यादिति इति सूत्रे यदि समुदायस्य निर्धार्यमाने अन्वयः क्रियते तदा उद्देश्यतावच्छेदक संबंध घटितया एव अन्त्यत्वस्य ज्ञानं भवति। तर्हि अन्त्यत्व पुनर्विधानं निरर्थकम् एव प्रयोगः नास्ति। तर्हि अन्त्यत्व इति उद्देश्य भावेन एव भवितुं शक्यते। अत एव समुदायस्य पृथक्कृति प्रयोग धर्म एव अन्वयः कर्तव्यः न तु विधीयते। ज्ञात एव भवति। तर्हि अत्र पृथक्कृति प्रयोग धर्मे अन्वयः कर्तव्यः। अत्र अस्य वृत्ति वर्तते अचा मध्ये तत् पुरुषोत्तमः इत्यत्र पुरुषस्य उत्तमेन सह समासः वर्तते। तर्हि अत्र पृथक्कृति प्रयोग धर्मे अन्वयः क्रियते। अतः पुरुष उत्तमे द्वयोः मध्ये समासः नैव भवितुं शक्यते। समासः वर्तते किन्तु यदि कर्मधारय समासः यदि बहुव्रीहि समास क्रियते षष्ठी समास कृते आपत्ति वर्तते। यदि अत्र निर्धारण षष्ठी वर्तते तर्हि अत्र पुरुषस्य उत्तम पदार्थेन सह समासः नैव भवितुं शक्यते। निर्धारण षष्ठी
निदान षष्ठी नास्ति अतः अत्र कर्मधारय समासः वर्तते तत् अस्य सूत्रस्य वृत्तिः वर्तते अचामतयो अन्त्यः तस्मात् पर तस्यैव मिदागमः भवति अचामध्ये अजारब्ध समुदायमध्ये यो अन्त्य अस् तस्मात् पर तस्य यम उद्देश्य मिदागम विहित तस्यैव समुदायस्य अवयव भवति यथा नपुंसकस्य जलचैत्य सूत्रेण नुमागम विधीयते अत्र ज्ञानधन जस सुषीति सूत्रेण जस स्थानस्य आदेश भवति ज्ञानधन याति भवति तदनन्तरं नपुंसकस्य जलचैत्य नपुंसक जलचैत्य सूत्रेण नुमादि भवति तथा ज्ञान इति आजारब्ध समुदाय मध्ये नकरोत्ते आकारात् आजारब्ध ज्ञानमिति आजारब्ध समुदाय तेषां मध्ये अन्त्यस् नकारोत्पत्ति आकार तस्मात् परैव नुगाम विधेयते पर यम उद्देश्य नुमागम विधीयते यानी आ इति उद्देश्य नुमागम विधीयते आ समुदाय नपुंसकस्य जलचि आजन्तस्य जलजः नपुंसकस्य स्थाने नुमागम भवति सर्वनाम स्थाने परे नुमागम भवति सर्वनाम स्थाने परे आजन्त ज्ञानमिति आजन्तम् उद्देश्य नुमागम विधीयते तर्हि तस्यैव अन्तावयव नुमागम भवति अन्त भवति तस्य तर्हि ज्ञानम् इति भवति इति अवस्थायां सर्वनाम स्थाने च सम्भवति सूत्रेण नान्तस्य अङ्गस्य उपधाया दीर्घ भवति सर्वनाम स्थाने परे तदा ज्ञानानि इति सिद्ध्यति ज्ञानानि इति सिद्ध्यति यदि नुमागमः अभक्तः स्वीक्रियते तदा वहम्ल्य इति प्रयोग नैव सिद्ध्यति तथा वह अप्रेह इति सूत्रेण वह अप्रे उपपदे लिय धातो खस् प्रत्यय भवति वह अप्रे लिह इति सूत्रेण वह अप्रे उपपदे लिय धातो खस् प्रत्यय भवति तदा वह लेडि इति वह लिह इति भवति वह आम लिय खस् इति अवस्थायां सुपधातु प्रातिपदिक संज्ञा भवति तदनन्तरं सुपधातु प्रातिपदिक सूत्रेण उपपद समास वह आम लिय खस् इति अवस्थायां आम लुप भवति अनन्तरं वह लिय भवति तदनन्तरं आजन्तस्य इति सूत्रेण अरुर्दृशदन्तस्य मुम् इति सूत्रेण कृदन्ते परे अजन्तस्य स्थाने मुमागम विधीयते अजन्तस्य मुमागम विधीयते तदा वह उद्देश्य अवयत्वावच्छिन्न विधेयताश्रयत्वम् आगम वह इत्यत्र मुमागम इति मकारोद्देश्यते वह उद्देश्य म्हणजे आजारब्ध समुदाय उद्देश्य मुमुदीयते तस्यैवान्ताय भवति तदा वहमिति भवति तदनन्तरं मोनुस्वार इति सूत्रेण मान्तस्य पदस्य अनुसार भवति जलिपरे तदा वहं लिह इति सिद्ध्यति यदि अभक्तः स्वीक्रियते तदा वहमिति मकारस्य पदान्त मकारेव न मिलिष्यति तदा तत्र अनुसारेव न भवति तदा वहं लिह इति रूपं न सिद्ध्यति अथवा अत्र समुदायस्य अन्तावेव स्वीक्रियते न तु अभक्तः इति उक्तः पूर्वम्